पूजा खत्म भऽ गेलै। हुनके दुआरे लेट भेलै ने। ते आब जाइ छी हम फल्लाँ आनै लए, आब जाइ छी, रुकू, हम नहा लै छी। बौआ, तू सब किछु केने छहक कि नहि? बापू तोरा सबके काल्हि इसकुलो छै? काल्हि इसकुल छै। ओ कहै छै नहि, अहाँ कहै छी हँ। एक तऽ हमर छोड़ा इसकुल नहि जाइ छै, ताहि पर से अहाँ कहै छी छै, ओ कहै छै नहि छै। किछो नहि कहै छियै। किछु नहि पढ़ै, कखन पण्डिते लेट अबैया करैया। देखला सुनलाके बाद किछु नहि कहै छियै। जेकरा जे करऽके छै से करै जाइ। से तऽ अहाँके पिताजी सेहो सएह कहै छलखिन। हिनकर नजदीकसँ चिन्है छनि, पिताजी तक चिन्है छनि। हिनका ताहि दुआरे इहो एहन मस्त आदमी छथि। चल तू ले ये लऽ लेतै साथ ले। एकटा दुनू लऽ लीजिए। शंकर भाई तऽ राखि ले हाथमे, शंकर भाई तऽ ठीक छै, राखो नीचा राखो। चल, घंटी बजाउ, घंटी कतऽ है? घंटी बामा राखू आसन पर आ अक्षत लिअ, अक्षत भिजा लिअ, अक्षत तिल सबके भिजा लिअ। जल जल दियौ कनि ओहिमे। दियौ, कनि बेसी दऽ दियौ, जल भिज जेतै। एकदम नहि पानि दऽ दियौ कनि, अथी कऽ दऽ ने, सबके हरा जेतै ओहि जगह। घी लऽ कऽ दियौ ने। ऋत्विक, आ घी लऽ कऽ दियौ ने। अरे भाई, रुक जा, तिल में दे। सब सेहो देखै छियै। अच्छा चलो, कोई बात, चलो, अक्षत उठाओ, घंटी बजाओ, अक्षत उठाओ। हाँ। भूर्भुवस्व श्री श्री गणपत्यादि पंचदेवता बिहारक्ष इह तिष्ठ। एहिठाम जो एक किनारा से लाइन से पूजा करब, जेना एकटा कुर्सी बगल में लगबै छै ने, तहिना लाइन से बारी बारी पूजा करब। ताहि हिसाब से जगह बना कऽ राखू एहिठाम। हाँ, राखू। जल लिअ, एतानि पाद्या जल, ओ अर्घा लऽ कऽ दिया, आब लोटा लऽ कऽ नहि। एतानि पाद्या, फिर बामा हाथे, राइट हैंड से होगा ना, घंटी, लेफ्ट हैंड में घंटी रहेगी। एतानि पाद्या अर्घा आचमन्यानि स्नान्यानि कुण्डाचमन्यानि भूर्वस्व गणपत्यादि पंचदेवता भ्यो नमः। इदमनुलेपनम, फूल देने छै चाम में, फूल लगा एना उठा के छीटा लगा दियौ चाम के। इदमनुलेपनम भगवते श्री भगवते श्री हाँ, गणपत्यादि पंचदेवता भ्यो नमः। इदमक्षतम। आओर कोनो चीज नहि हैत? हाँ, इदम अक्षत माने चावल। इदमक्षतम भगवते श्री गणपत्यादि पंचदेवता भ्यो नमः। दूटा सब दियौ ने। पूजा भऽ रहल यऽ तऽ अच्छा। अलग अलग छै ने सबटा। नहि, ई हाँ, दियौ, अलग अलग दियौ। भऽ गेलै? कथी देलक? अक्षत देलक आ फूल लिया। इदम पुष्पम, एकटा फूल, भगवती श्री गणपत्यादि पंचदेवता भ्यो नमः। छोड़ दो, फूल मतलब दे देना है वहाँ पर। हाँ, चंदन जब चढ़ाना है तब से वो छोड़ना है। चंदन वाला फूल दे दिया। फूल नहीं चाहिए अलग से, सीधा वो फूल। चंदन वाला फूल दे दिया। अच्छा, कोई बात नहीं, दे दो, तो दूसरा फूल रख लो। रख दिया, रख दिया, अरे रख दिया। ठीक है, फूल बना लिए। अब दूर्वा लिया, दूध दूध। इदम दूर्वादलम, एक दूध लिया। इदम दूर्वादलम भगवते श्री गणपत्यादि पंचदेवता भ्यो नमः। बेलपत्र लिया का, इदम बिल्वपत्रम हुआ छै, हुआ, इम्हर इम्हर बीचमे। इदम बिल्वपत्रम भगवते श्री, बेलपत्र उल्टा के करै छै, उल्टा। भगवते श्री गणपत्यादि पंचदेवता भ्यो नमः। जल लिया आ जल लगा ओ प्रसाद रखलियै ने ला, एना के उसने देबै, एना के आ जल छोड़ि देबै सबटा पूजा करियै सबटा। ठीक छै? हाँ, ओ वाला प्रसाद। हाँ, जल लिअ। एतानि गन्ध पुष्प धूप दीप ताम्बूल यथाभार नानाविध, एना बैसते बैसते एना एना घुमा दे बैसते बैसते। गन्ध पुष्प धूप दीप ताम्बूल यथा, ई सबटा धूप दीप तक नानाविध नैवेद्यादि भगवती श्री गणपत्यादि पंचदेवता भ्यो नमः। आचमन जल करब। एतानि आचमन्यानि कुण्डाचमन्यानि गणपत्यादि पंचदेवता भ्यो नमः। एक पुष्पांजलि, फूल लऽ लिअ, फूल लगा दियौ तऽ एक पुष्पांजलि। एक से दूसरा दीप उठा के उम्हर दऽ दियौ, दूसरा बुझलियै? एक पुष्पांजलि भगवती श्री गणपत्यादि पंचदेवता भ्यो नमः। कतऽ कतऽ पूजा करै छी, कतऽ रखै छी, जते पूजा करै छी ओहिठाम चढ़ेबै। हाँ। नहीं समझो वो पांच जत्रा का श्लोक बोलिए। वो एक मुंह को दिए नहीं एक मुंह को भगेल आ फेर तिल लिअ तिल तिल तैयो ओम भूर्भुवः भगवान विष्णु यहाँ आगच्छ जल्दी सोए बगल में। अब एक कुर्सी में देवता बैठ गए, अब अगले बार में कुर्सी रहा तो उस पर दूसरे देवता बैठेंगे ऐसे, ठीक है। भगवान विष्णु यहाँ आगच्छ यदि एतानि आद्या अर्घा आचमन्यानि स्नान्यानि कुण्डात्मन्यानि भगवते श्री विष्णवे नमः। चन्दन निर्मलेपनं भगवते श्री विष्णवे नमः। एते यवतिला जौ तिला का बलिया जौ आई फाइन जौ तिल है ना, उठाओ जौ और तिल, वो तिल है ये जौ, दोनों मिला के लो ना जौ और तिल। हाँ एते यवतिला भगवते श्री विष्णवे नमः। सचंदन तुलसी पत्रम, तुलसी पात का लगा लिया। सचंदन तुलसी पत्रम भगवते श्री विष्णवे नमः। वो बालक के थोड़ी चल से है ना विष्णवे नमः बोले। हाँ इदम पुष्पम, बेसी फूले दू चारिटा फूल खा देबै तऽ एतानि पुष्पाणि, ठीक छै। भगवते श्री विष्णवे नमः। अब अहाँके भाग देखू ककर भागल जाइए, लाइन से बात छै ना। फूल भऽ गेल डूबि लिअ। इदम दुर्वादनं भगवते श्री विष्णवे नमः। इदम बिल्वपत्रं भगवते श्री विष्णवे नमः। अब फिर जेना कहिए गंध पुष्प धूप दीप तांबुल, गंध पुष्प एतानि गंध पुष्प धूप दीप तांबुल यथाभाग नानाविध नैवेद्यादि भगवते श्री विष्णवे नमः। हाँ, फिर कहियो आचमन्यानि पुण्याचमन्यानि भगवते श्री विष्णवे नमः। एक पुष्पांजलि, पुष्पांजलि भगवते श्री विष्णवे नमः। प्रणाम करियो। हो गेल। अब कुश हाथ में लऽ लिअ, एगो शालिग्राम भगवान के अच्छा सुपारी ऊपर सुपारी लऽ लिअ, दूटा शालिग्राम तऽ नहि हेतै, सुपारी बड़का दियौ तऽ दूटा सुपारी नहि एकटा तऽ शालिग्राम छथिन ना। एकटा सुपारी ओहिठाम दऽ दियौ, सब सुपारी तुलसी पात दऽ कऽ सुपारी राखू, तुलसी पात राखू पहिले एहिमे सरायमे, तहन सुपारी दियौ। तुलसी पात ओहि सराय मे जे ऊपर सराय राखल है ताहि पर तीनटा जोड़ै छी। कलश पर। हाँ तीनटा दिया। नहीं हटा दियौ ने एकटा। दिया। देलियै सुपारी राखू, दे दियौ सुपारी बीच में, ठीक से लगाउ ने सुपारी। अहाँके नहि, अहाँके भगवान छथि ना, ठीक करू ने ओकरा, देखू अथी वला, हाँ। ओहिमे से परस निकालि कऽ अइए अइए एते। भए गेल, हाँ चलू। आब संकल्प लए एकटा सुपारी अलग से देने हैब, कनि तिल लऽ लिअ हाथमे, सुपारी लऽ लिअ, किछु पाइ दऽ दियौ संकल्प लए, किछु पाइ दियौ ने। सबटा पापा अहाँ लगमे नहि खुला पाइ किछो? कते देर? 2-4-5 हजार दऽ दियौ। ओ, ठीक है। कथी बोलै छी की? संकल्प पैसा ओ अमित है। कते छै? तऽ कते की 5 रुपया 10 रुपया देबै ने। वो बदलखिन ना कहीं ठका नहि जाए। 5,000 5,000। हाथ में रखो। हाँ। पंडित जी सब पाइ मंगैत रहै छै हरदम। अच्छा। राखी एक आदमी। जल दऽ, जल दऽ, पास। और ओम अस्यांग रात्रौ। बेटा कुश हाथ में राखो ना, कुश जेना ओहि बीचे कुश राखू ना। जेना एकरा राखू हाथ में, होइन, हाँ, ओम अस्यांग रात्रौ कृतैतत् मासानां मासोत्तमे मासे अगहन मासे शुक्ले पक्षे अद्य चतुर्दश्यायां शुभतिथौ। की बात छियौ? बुधवासर मंगल छै, आइ बुध छै। मंगल छै। बुध छै, बुध छै। हम तऽ बुधवासर हितायाम सकल शास्त्र श्रुति स्मृति पुराणोक्त फल प्राप्ति कामनया अमुक गोत्र गोत्रे उत्पन्नोहम नाम दिया सर्वनाम उत्पन्नोहम भऽ अपन नाम लऽ लिअ सर्वनाम। हाँ, यथा कायिक वाचिक मानसिक सर्वविध पीड़ा निवृत्ति पूर्वकम नैरुज्य दीर्घायु धन्य धान्य समृद्ध्यर्थम विद्याया बुद्धि प्राप्त्यर्थम। करवा न दियौ। प्राप्त्यर्थम इप्सित कामना सिद्ध्यर्थम सकल परिवार सर्वविध पीड़ा निवृत्ति पूर्वकम नैरुज्य दीर्घायु समृद्ध्यर्थम। हाँ, अंग देवता पूजा पूर्वक श्री सत्यनारायण पूजनम तत् कथा श्रवणम च हवनम ममम करिष्ये कारिष्ये च। जब विष्णु पूजा के लिए तो छोड़ दियो, कुछ छोड़ दियो। हाँ, एक दम दियो, एक दंडाय विद्महे वक्रतुंडाय धीमहि तन्नो दंते प्रचोदयात्। बेटा राइट हैंड और लेफ्ट हैंड नहीं लगाना है। जाउ ओहि कात लऽ जाउ, ओहि कात के राखू। नहीं जाना, राखू। ओहि कात लऽ जाउ, पूरा लऽ जाउ। एक जल खसा दियो तक संकल्प छोड़ दिया। हाँ, सुपारी से उठा के भगवान विष्णु में छोड़ दिया, छोड़ दियो जाओ। और सुपारी उठाकर तीन किनारे जितना भगवान विष्णु की पूजा के लिए रखने उठा रख दियो, उठा के किनारे को लिया। भगवान विष्णु पर नहीं, कात में, कात में रख दियो साइड में, कात में। भवे ओहि कात के राखू, ओहि कात। हाँ, हाँ, आप कुछ ओहि साइड राखू, दियो मत कुछ हाथ में लऽ लिअ, सबटा के समेट कोई कात में धऽ लिअ। ओहि कात में आर भगवान सबके पूजा हेतै। चलो आप जाइए, आप बारी बारी देखियौ। विष्णु पूजा भऽ गेलै आ फेर लाइन से दोसर भगवान पूजा हेतै, लाइन से ओहि एहि लाइन हिसाबसँ से। एना कऽ करब पूजा। हाँ, चलू अक्षत लिअ। 9टा भगवान के पूजा हेतै, ताहि हिसाबसँ जगह राखब। अक्षत लिअ हाथ में, घंटी बजबैत बामा हाथ से। बामा हाथ से घंटी, घंटी बामा तरफ। हाँ, गुड। हेलो। जल दहिना तरफ, उधर जल ले लो। हाँ, कुछ रख लिया, अब नहीं हुआ, कुछ संभाल रख लिया, कुछ रख लिया ना, उम्हर साइड में रख भगवती लिया। नहि बना देलक? हाँ, टूटि जाइ छै तऽ केना बना देब? अहाँ पानिमे दऽ कऽ रखियौ ने तऽ तहन ने हेतै। तखने कहलहुँ अहाँके पानिमे भिजा कऽ राखू। चलू अक्षत देलहुँ, कहियौ ओम भूर्भुवः भगवती लक्ष्मी इहा गच्छ इह तिष्ठ। ओहि बगल में विष्णु जी के बगल में पूजा लक्ष्मी जी के। हाँ। एना करू। हाँ, जल लिअ। एतानि आद्या अर्घा आचमन्यानि स्नान्यानि पुनराचमन्यानि भगवती श्री लक्ष्मी नमः। विद्मनुलेपनम चंदन भगवती विद्मनुलेपनम भगवती श्री लक्ष्मी नमः। इदं सिन्दूराभरणं, सिन्दूर छै ने, ओ देखियौ फूल राखल सिन्दूर पर। हाँ, इदं सिन्दूराभरणं भगवती श्री लक्ष्मी नमः। इदमक्षतम्, अक्षत दिया। हाँ, इदमक्षतम् भगवती श्री लक्ष्मी नमः। हाँ, इदं रक्त पुष्पम लाल फूल देखकर दो भगवती श्री लक्ष्मी नमः। हाँ, इदं बिल्लुपत्रम भगवती श्री लक्ष्मी नमः। उल्टा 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 करू, एना चढ़ै छै, उल्टा करू। हाँ, एना चढ़ै छै। भगवती श्री लक्ष्मी नमः। गल्य एतानि गन्ध पुष्प धूप दीप, एना कऽ गन्ध पुष्प धूप दीप ताम्बूल भाग नानाविध घंटी नहि बजिया नैवेद्यादि भगवती श्री लक्ष्मी नमः। बजू फिर आत्मज्ञानी पुण्यात्मज्ञानी भगवती श्री लक्ष्मी नमः। डाल दियौ ने एक बेर आओर। आ किछु खेतमे लोक कुल्ला करै छै ने, तऽ आचमन मने कुल्ला करा जल देलियै। भऽ गेलै? एक पुष्पांजलि फूल लऽ लिअ। भगवती श्री लक्ष्मी नमः। भऽ गेलै? हाथ जोड़ि प्रणाम करू। फेर अक्षत लिअ। ओम भूर्भुवः भगवती सरस्वती गृहागच्छ जगदीश। जल एतानि चढ़बै छै तऽ हिंदी बजबै, ठीक छै? एतानि आद्या अर्घा आचमन्यानि स्नान्यानि आचमन्यानि भगवती श्री सरस्वत्यै नमः। विद्मनुलेपनम् भगवती श्री सरस्वत्यै नमः। इदं सुन्दराभरणं भगवती श्री सरस्वत्यै नमः। इदमक्षतम् इदमक्षतं भगवती श्री सरस्वत्यै नमः। इदं श्वेतपुष्पं सफेद से तो कोनो कर दियौ। भगवती श्री सरस्वत्यै नमः। एतानि पुष्पाणि भगवती श्री सरस्वत्यै नमः। इदं बिल्वपत्रं भगवती श्री सरस्वत्यै नमः। फूल बहुत रासे एतानि पुष्पान कऽ कऽ देलकै, ओ डाली करबा। हाँ, सब चढ़ेबाक छै ने। हाँ, बच्चा अहाँ एकरा दहिना कात राखि लिअ। ओहि कात राखि दियौ, दूर दूर मे सुविधा हेतौ, ओहि कात राखि दियौ। जतऽ बेलपत्र राखि आ हुनके ओहिठाम जल लिअ। एतानि गन्ध, एना जे प्रसाद भोग लेबै तेना ओ वला प्रसाद छै ने प्लेट मे छोटकी मे, ओ वला एना कऽ घुमा कऽ, एना कऽ धूप दीप देखा कऽ ओहिठाम राखू। एतानि गन्ध पुष्प धूप दीप ताम्बूल यथा भाग नानाविध नैवेद्यादि भगवती श्री सरस्वत्यै नमः। आचमन्यान फेर जल दियौ। पुनराचमन्या भगवती श्री सरस्वत्यै नमः। एक पुष्पांजलि भगवती श्री सरस्वत्यै नमः। प्रणाम कर जाओ। रेडी हो जाओ, भगवती के प्रणाम करो। फेर अक्षत लिअ। भूर्वस्व श्री आदि पुरुष इहा गच्छ इह तीष्ठ। फूल के हमर कर दियौ आ लग मे दियौ, हाँ। चलू जल लिअ। एतानि आद्या अर्घा आचमन्यानि स्नान्यानि पुण्डाचमन्यानि भगवते श्री आदि पुरुषाय नमः। फेर दीप जलान दियौ, फेर दीप जलान दियौ। की भेलै? आब हो जाएगा देबै। चलू इदमनुलेपनम भगवते श्री आदि पुरुषाय नमः। इदमक्षतं भूर्वस्व श्री आदि पुरुषाय नमः। सचंदन तुलसी पत्रम भगवते श्री आदि पुरुषाय नमः। चंदन लगा दियौ तुलसी मे एकटा। छै पूर्व दिश छै। ई भेलै यौ, हाँ। भेलै? देलियै? फूल लिअ। इदम पुष्पम, एतानि पुष्पाणि भगवते श्री आदि पुरुषाय नमः। हाँ, इदं दूर्वादलं भगवते श्री आदि पुरुषाय नमः। इदं बिल्वपत्रं भगवते श्री आदि पुरुषाय नमः। फिर जल लग। एतानि गंध पुष्प धूप दीप तांबूल यथा भाग नानाविध नैवेद्यादि भगवते श्री आदि पुरुषाय नमः। आचमन्यानि पुनराचमन्यानि भगवते श्री आदि पुरुषाय नमः। एक पुष्पांजलि, एक पुष्पांजलि भगवते श्री आदि पुरुषाय नमः। प्रणाम कर जाओ। फिर अक्षत दिया वैसा आगा। भूर्वस्व अक्षत लिया। भूर्वस्व श्री अनादि पुरुष इहागच्छ इहतीष्ठ। जल एतानि पाद्यार्घा आचमन्यानि स्नान्यानि पुण्डाचमन्यानि भगवते श्री अनादि पुरुषाय नमः। इदमनुलेपनं भगवते श्री अनादि पुरुषाय नमः। इदमनुलेपनम् अनादि पुरुषाय नमः। इदमक्षतं पूर्वस्व श्री अनादि पुरुषाय नमः। सचंदन तुलसी पत्रम भगवते श्री अनादि पुरुषाय नमः। एतानि पुष्पाणि भगवते श्री अनादि पुरुषाय नमः। इदं दूर्वादलं भगवते श्री दूर्वादलं श्री अनादि पुरुषाय नमः। दुई बेटा, दूर्वादल माने दुई जे होइ छै घास जेना जे छै से। हाँ, इदं बिल्वपत्रम भगवते श्री अनादि पुरुषाय नमः। जल एतानि गंध पुष्प धूप दीप तांबूल यथा भाग ताश के गाछ पर 2 मिनट आबै, सारी साग लेने आयल। निवेद्या भगवते श्री अनादि पुरुषाय नमः। आचमन्यानि पुण्डात् भगवते श्री अनादि पुरुषाय नमः। एक पुष्पांजलि फूल लगाओ। एक पुष्पांजलि भगवते श्री अनादि पुरुषाय नमः। प्रणाम कर दो। बहुत बहुत नहीं जो और काज है ना फूल के सदा। चलो फिर अथी लिया अक्षत लिया फिर सब भूर्वस्व श्री इंद्रादिक दस दिग्पालः इहागच्छतम इह तिष्ठतम। बगल में जल एतानि आद्या अर्घा आचमन्यानि सान्यानि इंद्राचमन्यानि इंद्रादिक दस दिग्पाले भ्यो नमः। इदमनुलेपनं श्री इंद्रादिक दस दिग्पाले भ्यो नमः। इदमक्षतम श्री इंद्रादिक दस दिग्पाले भ्यो नमः। सचंदन तुलसी पत्रम इंद्रादिक दस दिग्पाले भ्यो नमः। एतानि पुष्पाणि इंद्रादिक दस दिग्पाले भ्यो नमः। इदं दूर्वादलं श्री इंद्रादिक दस दिग्पाले भ्यो नमः। इदं बिल्वपत्रं भगवते श्री इंद्रादिक दस दिग्पाले भ्यो नमः। बेटा फेंके क्या आराम से सीधा रखो ना। हाँ जल लिया। एतानि गंध पुष्प धूप दीप तांबूल भाग। हाँ जल जल फूल नहीं जल। ध्यान रखो इधर गलत बात है गुस्सा। गंध पुष्प ध्यान इधर होना चाहिए, नहीं आता चलो समझ में आता है, ध्यान भी होना चाहिए। गंध पुष्प धूप दीप तांबूल यथा भाग नाना विध नैवेद्यादि भगवते श्री इंद्रादिक दस दिक्पाले बोलो ना साथ में भ्यो नमः। हाँ एक पुष्पांजलि भगवते श्री इंद्रादिक दस दिक्पाले भ्यो नमः। प्रणाम करो। हाँ, चलो फिर अक्षत लो। ओ भूर्वस्व साधि दैवत स प्रत्यधि दैवत विनायकादि पंचक सहित नवग्रहा इहागच्छतम इह तिष्ठतम। जल्य एतानि आद्या अर्घा आचमन्यानि स्नान्यानि पुण्डाचमन्यानि भगवते श्री नवग्रहेभ्यो नमः। इदमनुलेपनं भगवते श्री नवग्रहेभ्यो नमः। इदमक्षतं पूर्वस्व भगवते श्री नवग्रहेभ्यो नमः। इदं पुष्पम् एक पुनर्यो भगवते एतानि पुष्पाणि भगवते श्री नवग्रहेभ्यो नमः। एतानि दुर्वादलानि भगवते श्री नवग्रहेभ्यो नमः। इदं बिल्वपत्रं बिल्वपत्र भगवते श्री नवग्रहेभ्यो नमः। जल्य फिर से एतानि गंध पुष्प धूप फिर समिति के अच्छे जरा लिखे पहले गंध पुष्प धूप दीप तांबूल भाग नाना विध नैवेद्यादि भगवते श्री नवग्रहेभ्यो नमः। आचमन्यानि पुण्डाचमन्यानि भगवते श्री नवग्रहेभ्यो नमः। एक पुष्पांजलि तयो ब्रह्मा हाथ जोड़ के फूल लगा हाथ जोड़ लिया। तयो सूर्यं सौर्य मथेन्दु रुच पदवीं सन्मंगलं मंगलः सद्बुद्धि च बुधो गुरुश्च गुरुतां शुक्रं सुखं संसनिं राहु बाहुबलं करोतु सततं हेतुं कुलस्योन्नति नित्यं प्रीति करां भवन्तु मम ते सर्वे अनुकूला ग्रहा ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमि सुतो बुधश्च गुरुश्च शुक्रः शनि राहु केतवः सर्वे ग्रहा शान्ति करा भवन्तु। एक पुष्पांजलि भगवते श्री नवग्रहेभ्यो नमः। प्रणाम को छोड़ दिया। चलो अब तिल लिया आपने वही बगल में भूर्वस्व श्री हनुमंत सहित गीत नहीं हो भैया हनुमान जी कौन अच्छा भऽ गीत सब। हनुमंत सहित ससित राम छुणौ यहाँ गच्छतम मिह तिष्ठतम। जल्य एतानि आद्या अर्घा आचमन्यानि स्नान्यानि पुण्डाचमन्यानि पूर्वस्व हनुमंत सहित ससित राम छुणाभ्यां नमः। इदमनुलेपनं पूर्वस्व हनुमंत सहित ससित रामक्षणाभ्यां नमः। एते यवतिलाः जौ और तिल फिर से मिलाकर पर बेटा उससे नहीं, जौ उठाओ तिल में मिला लो, ऐसे करके उठा लो। एते यवतिलाः जौ मिस कर रहा है। एते यवतिलाः भगवते श्री हनुमंत सहित ससीताराम नमः। सचंदन तुलसी पत्रम हनुमंत सहित ससीताराम नमः। एतानि पुष्पाणि हनुमंत सहित ससीताराम नमः। एतानि दुर्वादलानि हनुमंत सहित ससीताराम नमः। इदं बिल्वपत्रं नमो बिल्बिने च कवचिने च नमो वर्मिणे च वरुथिने च नमः। सुताय सैन्याय दुन्दुभ्याय चा अनन्याय भगवते श्री हनुमंत सहित ससीताराम नमः। एतानि गन्धपुष्प धूपदीप ताम्बूल यथाभाग नानाविध नैवेद्यादिभिः भगवते श्री हनुमंत सहित ससीताराम नमः। आचमन्यानि पुण्डाचमन्यानि हनुमंत सहित ससीताराम नमः। एक पुष्पांजलि रामाय रामभद्राय रामचंद्राय वेधसे रघुनाथाय नाथाय सीताया पतये नमः। मनोजवं मारुत तुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानर यूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अतुलित बलधामं हेम शैलावदेहं तनुजवनकृशानुं ज्ञानि नामग्रगण्यं सकलगुणधानं वानराणामधीशं रघुपतिप्रियभक्तं पादजातं नमामि। हनुमन्त सहित ससीतांशनाभ्यां नमः। प्रणाम कर दो। अर्घा में अर्घा उठाओ, जल फेंक दो। अर्घा मतलब हाँ, वही में अक्षत दऽ दियौ, ओहिमे अक्षत दऽ दियौ, फूलो दऽ दियौ, चावल चावल दऽ दियौ। प्लेट से नीचा में दऽ कऽ कहियौ ब्रह्मणे नमः। हाँ, अक्षत दऽ दियौ, ओहिमे फूलो दऽ दियौ, ओहिमे नीचा में दऽ कऽ प्लेट से बाहर, जेना प्लेट से बाहर दऽ कऽ खा दियौ ब्रह्मणे नमः। यहाँ बाहर दऽ कऽ हाँ, एक हाथ ऊपर सामने दऽ दियौ, कहियौ ब्रह्मणे नमः, प्रणाम करियौ। चलू हाँ, फूल लऽ कऽ हाजिर। आराम आराम से पढ़ेबै छै, बच्चा छै। हमरा नहि बुझल, हम पैघ नहि छी। ताहिमे ओ ओकर कनि विशेष ध्यान रखबै। कहियौ फूल लगा जरूर आ भगवान के ध्यान करबै। अहाँ पहिले एकटा काज कर लिअ, रुकू पहिले अहाँ रुकू, अहाँ एकटा की करू, अथी उठाउ, तिल उठाउ, नहि ओ छोड़ू ने, तिल लिअ अहाँ पहिले। कहियौ ओम मनोर ज्योतिर्युक्ता माजस्य बृहस्पतिर यज्ञ नीमं तनु वरिष्ठं यज्ञ त्वं सम्मन् दधातु विश्वे देवास इह मादयन् तामो प्रतिष्ठत भगवते सत्यनारायण महालक्ष्म इह तिष्ठ स्वप्रतिष्ठितो स्वर्गो भवति। आप भगवान विष्णु बुझिकऽ आ भगवान विष्णु छथि सामने, सत्यनारायण छथि सामने, ठीक छै? लिअ फूल लऽ हाथ जोड़ू, फेर फूल लऽ हाथ जोड़ू। हाँ, कहियौ ओम ध्यायेत् सत्यं गुणातीतं गुणत्रय समन्वितं लोकनाथं त्रिलोकेशं पीताम्बर धरं हरिं इन्दिवर दलश्यामं शङ्खचक्र गदाधरं नारायणं चतुर्बाहुं श्रीवत्स पद्म भूषितं गोविन्दं गोकुलानन्दं जगतः पितरं गुरुं इदं ध्यानपुष्पं भगवते श्री सत्यनारायणाय नमः। प्रणाम करू हुनका। अब अर्घा में कनि जल में कनि तिल दऽ दिअ, अर्घा में जल में कनि तिल दऽ दिअ। दऽ दियौ। हाँ, कहियौ ओम व्यक्ताव्यक्त स्वरूपाय ऋषिक पतये नमः। मया निवेदितो भक्त्या अर्घोऽयं गति गृह्यताम् एको अर्घः भगवते श्री सत्य नारायण। अब वहाँ पूजा हो रहा है ना? एको अग्रह भगवते श्री सत्यनारायणाय नमः। अब जो चढ़ाओगे यहाँ चढ़ाओगे ना। चलो शंख में, शंख में शाम का शंख देखियो शाम। वहाँ ऊपर में हाथ। हाँ, अपना हाथ पाँव वहाँ से उतार लो, आराम से उतारो। शंख हाथ उतारो। दोनों में जल भर लिया। शंका दे देने का। Thank you. अब फूल जल भरू, यहाँ लगे जल भरू, और मैं अभी मैं चांग लगा दियो, ये मैं चांग लगा दो दियो, इधर तुलसी पात चांग लगा दो दियो, तुलसी पात चांग लगा दो दियो, तुलसी पात दो दियो, कभी तिल दो दियो, इधर कहीं हम ना जाते हैं, हमें हम पंचामृत बना के रखने से बीच में हम कहो ना तो कहीं निशान कर दो, ठीक है? टिफिन बाटी में रखने अरे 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 इधर जल ना कहीं मैं दो निशान भरला हूँ जल्दी घंटी बजाओ मामा हाथ से कहाँ फंसे है निशान निकुल में भगवान के स्नान करवा दे भरो ना ओहो अरे लोटा लगा भरो ना पूरा संग दाहिना हाथ पकड़ो और लेफ्ट हैंड से घंटी बजाओ तो स्नान करा भगवान का। हरिः ॐ मा सहस्रशीरखा पुरुषः सहस्राक्षः सहस्रपादसभूमिपुं सपितत्वेतद्वाद्यतिशतदशङ्गुलं मा पुरुष एवेदं सर्वं यद्भूतं यच भाग्यं मा उदामृतवशेषा नो यदन्नेनातिरोहति एतावानश महिमा। और चलिए ना महिमा तेजायांश पुरुषः पादोष विश्वं भूतानि त्रिपादशामृतं दिविः त्रिपादोर्ध्व उदै पुरुषः पादोषेहा भव पुनः ततो विकं जगामशासनान्वसने अभि ततो विराट जायत विराजो अधिपूरुषः सजातो अथ विपजात भूमिं मधो पुरः तस्मादजात सर्वौतरिचः शामानि जगिरे छन्दागुं जगिरे तस्मादजो तस्मादजायत तस्मादस्वा अजायन्त ये केचो भयादतः गावो हजगिरे तस्मादस्माजातः अजावयः संयज्ञं वैरिके प्रोक्षं पुरुषं जातमनुतातेन देवान् अयजन्त साध्यारिकर्षयत् पुरुषं ददतो कविघातकल्पयन्न मुखं किमस्यासीत किं बाहु किं भवान् भजन् भवान् भजन् मुखं किमस्यासीत किं मुरुपादाउचेते ब्राह्मणोच मुखमासीत बाहुराजन्यः जल्दी बाहुराजन्यः कृता ऊरुर्दर्शनैष पद्मागुं पद्मागुं सूर्यो सूर्योया चन्द्रमां सुराशोः सूर्यो वजायत सूत्राद्वायुष प्राणिनाग्निरजायत नाभ्या आसीदनन्तरिषुं शेषो देवो समोत्तमः अभ्यां भूमिपिता सूत्रादथा लोकान् कल्पयन्न यत्पुरुषेणादिधाद्दैवा यजमतं वदामसन्तोष श्रीराजं श्रीमः सर्वदे सप्ताशा सन्तर्दर्शे सप्तगुणिता यथाह देवा जगन्धन्वाना अवधं पुरुषं भजं जगेन जगमयजन्त देवास्तानि धर्माणि पचमान्यासन्नः देहनाकं महिमानः सतन्त्रयसपूर्वे साध्याः सन्ति देवाः। भगवान के उठाओ राखो संग राखो इन्हें राखो इन्हें राखो भगवान का उठाओ ये ना बढ़िया से मिलो भगवान के में क्या हाँ ना छोड़ो सब एना के भगवान के मिलू लग रहा है साफ करना है ना एकदम। अब उठाओ भगवान उठा लेना मेरे को उठा लिया अपना गमछा पूजा गमछा है ना गमछा में बढ़िया से पोछू लगे था उठाओ भगवान बेटा पहले हम कर लिया हम कर लिया वैसे पूछो भगवान सुंदर से पूछो ना ना चैनल में निकल के निकाल दिया खाली कर दो हाँ खाली कर दो राधा निकली दियो में नहीं में कृष्ण से मिलने जाती है राधा पूछो हाँ कोई नहीं खाली कर राधा निकली तुलसी पात रखो ना तुलसी पात दियो पहले। हाँ अब जो फिर से रखो, हाँ रखो इनको, चलो जो रखो उस बात का रखो। जल लिया, अब आप जो चढ़ेबै जल न तऽ बाहर चढ़ेबै, ठीक छै, कलश के बाहर चढ़ेबै। हाँ कहियो एतानि स्नानान्ते आचमन्यं जलं भगवते श्री सत्यनारायणाय नमः। अब एकटा वस्त्र हेतै ओहिमे देखियौ, दुनू लऽ लिअ, एना मोड़ि कऽ, हाँ एना मोड़ि कऽ, एना कऽ कनि बता दियौ, ये ओहि कात पर वस्त्र कनि बढ़िआँ से लगा दियौ, बामा हाथ राखू वस्त्र एखन, दाहिना हाथ में जल लिअ, ऐसे लेफ्ट हैंड में वस्त्र रखो, दाहिना हाथ से जल उठाओ। कहियो इमे रख लवती, बामा हाथ राखू, देखो अथी कहियो इमे रक्त वस्त्रम बृहस्पति दैवतम भगवते श्री सत्यनारायणाय नमः। वहाँ जल गिराओ जैसे गिराया था। हाँ अब दियो कहीं वस्त्र बढ़िया से लगाओ, लगा दियो, हाँ छोटा करके लगाओ और थोड़ा ऐसे ऐसे लगाओ लंबा, ऐसे अभी जाता है। नहीं ऊपर कर दियो भगवान ने खसा दो, स्थिर चित्त से करो, बहुत मन सामने है, बैठ डाल दो, ढक दो, बड़ा कर दे, बड़ा कर। कोनो बात नहीं, चलो हाँ भगवान पर जलो देबऽ के छै, प्लस पूजो करऽ के छै। चलो हम करा देब, हम बुझि लिया, हाँ एलहुँ तऽ रहना नहीं, बैसल से दऽ दियौ। लंबा कर दो ना। हाँ ऐसे ही, हाँ सराय नहि खसा बेटा, चलो ठीक है भाई। अब हाँ इमहर आउ, जाउ उम्हर जाउ, हम कऽ देबै, जाउ। लिया, ये बामा हाथ रखो, बेटा बामा लेफ्ट हैंड, बामा लेफ्ट हैंड में रखो और दाहिना हाथ से जल उठाओ। ओ इमे यज्ञोपवीते ढक ऐसे बृहस्पति देवता भगवते श्री सत्यनारायणाय नमः। ये नहीं ना हाथ से, ओए हाथ से गरम जल दियो, जल छोड़ो, ये पानी छोड़ो, जल लो, पानी में लो, समझे, जल दे लिया। सुपारी के बीच में राखू, जनेऊ एना कर दियौ जे भगवान पर ये चाहिए, छोड़ दो, चलो हो गया, छान लिया, एक मान लिया एकदम। हाँ राइट हैंड का इस्तेमाल करो, लेफ्ट हैंड का इस्तेमाल कम करो। वो वाला चांद, दूसरा चांद किसको दे दोगे पता क्या? श्रीखंड एकदम, श्रीखंड चंदनम, श्रीखंड चंदनम दिव्यम गंधाढ्यम सुमनोहरम विलेपनम स्वश्रेष्ठ चंदनम गति गृह्यताम भगवते श्री सत्यनारायणाय नमः। छोड़ फूल के, कल जो फूलो दोसर फूल एते यवति ला जौ लिअ, जौ कीन लिअ, जौ कीन लिअ। भगवते ढंग के आएगा, भगवते श्री सत्यनारायणाय नमः। एतानि पुष्पाणि भगवते श्री सत्यनारायणाय नमः। अब माला है तो तुलसी माला है तो इदम दुनू हाथ लिअ, दुनू हाथ से पकड़ू। तुलसी माल्यम हेमरूपां चमज्जलिं विष्णु विष्णु प्रमोदाय प्रमोदाय माल्यम भगवते श्री सत्यनारायणाय नमः। हनुमान नहीं करो बेटा, आराम से करो, छोटा फूल माला लियो, फूल की माला अवश्य राखब। माल्याग्नि सुगंधिनी मालत्याग्नि वै प्रभु मया नीतानि पुष्पाणि पूजार्थं प्रति गृह्यतां माल्यं भगवते श्री सत्यनारायणाय नमः। अब इधर तुलसी पात में सचंदन तुलसी पात में जोड़ दियो, भगवते श्री सत्यनारायणाय नमः। हाँ, वही वाला भगवान के भगवती चलो ये प्रसाद पकड़ा दियो, प्रसाद हाथ में लो। ऐसे ऐसे हाथ रखो हथेली पे, मतलब वो पकड़े रहेंगे। इधर हाथ को मतलब साथ पकड़ा होगा। आंसू से पग धोरई। हाँ, लेफ्ट हैंड में उसको रखो, राइट हैंड में जल लेना है। पग धोरई। लेफ्ट हैंड में उसको रखो, राइट हैंड में जल लेना है। हाँ, पकड़ लेना, पकड़ने नहीं हाँ, खींच पकड़ना। हाँ, पकड़ना। अयो पद्यं वस्तु गोविन्दं तुभ्यमेव समर्पितं ग्रहाण सम्भो भुक्त्वा प्रसीद परमेश्वर। इदं दपुंग नैवेद्यादि भगवते श्री सत्यनारायणाय नमः। एना देखा दो हाथ से। हाँ, देखा दो, मैंने उठा समझा कर देखो, इनाम उठा समझा कर देखा। हमने भाई देखो, जल्दी घंटे में बैठ। एतानि आत्मन्यानि पुण्यात्मन्यानि भगवते श्री सत्यनारायणाय नमः। मुरली मुरारी ऐसा काहे तू फिर बनाया। चलो, अब चौरठ कहाँ है? चौरठ ये वाला ल्यो न, जल लिया तुलसी देल छ न, जल लिया। ओम ओम एतानि एतानि पृथुका पृथुका अन्नानि अन्नानि भगवते श्री भगवते श्री सत्यनारायणाय नमः। देखा खाली भगवान दुनू हाथ से, दुनू हाथ से। भगवान अहाँ के भोग लगबै छै से सोचियौ। घंटी बजा के आचमन करो। एतानि आचमन्यानि आचमन्यानि भगवते श्री सत्यनारायणाय नमः। हाँ, फिर अथी लिअ, दही लिअ, बाहर दही लिअ, दही लिअ। दही दही दही। चलिए, तुलसी बाबू जी, कौन लिया? बाबा हाथ रखो, फिर से रखेंगे। लेफ्ट हैंड रखो। हाँ, देना हम जल। अभी तो मार चूड़ा चीनी अहूँ के राखल हुआ है। एहिठाम राखल देखाइए। हाँ, देखियौ। ओम सदधि। अखनी मार थोड़ा दही चीनी सोच कऽ। समझे का चित्ता अन्यानि भगवते श्री सत्यनारायणाय नमः। ई सोच कऽ जे चूड़ा दही चीनी फेर भोग लगबै छी। राइट हैंड में रखो ना, राइट हैंड कैसे उठाओ? बढ़िया से, हाँ। उठाओ। लाइए। राखो जी, लाइए। फिर आसमान करा दियो, जल लगाओ, घंटी बजे। एतानि आत्मन्यानि ब्राह्मण्यानि भगवते श्री सत्यनारायणाय नमः। आप एकरा देख लियौ, सब के जरूरत छै, उसे देख लियौ। इन्हें कुछ बात कर दीजिए। ठीक छै। जल लगा, घंटी बजाओ। साफ सफाई। ओम शर्करा कदली युक्तं गोदुग्धेन समन्वितं नैवेद्यम् उत्तमं देवं ग्रहाण पुरुषोत्तमम्। एतानि सुस्वादु दिव्यान्नानि भगवते श्री सत्यनारायणाय नमः। देखो तुम हाथ पकड़ लो। हाँ, ऐसे ऐसे सीधा ही दिखाना, बस पकड़ लीजिए, पकड़ लीजिए। फिर घंटी का आसन कराओ। एतानि आचमन्यानि तुलात्मन्यानि भगवते श्री सत्यनारायणाय नमः। आप जल लऽ लिअ आ सबटा प्रसाद के देखियौ, एक मिनट भोग ला दियौ। ओम कऽ दियौ, घंटी बजा दो। आ सबटा कनि बढ़ि दियौ, देखाइ दियौ। ओम बढ़ि दियौ। एतानि गन्धपुष्पधूपदीपाम्बुलिभाभान् नानाविध नैवेद्यादि भगवते श्री सत्यनारायणाय नमः। आचमन्यानि पुण्डात्मन्यानि भगवते श्री सत्यनारायणाय नमः। चलो, आप हम लोग कहाँ चलो? भगवान तुम्हारे ओम अमोघं पुण्डरीकाक्षं नृसिंहं दैत्य सूदनं ऋषिकेशं जगन्नाथं वागीशं वरदायकं गुणत्रयं गुणातीतं गोविन्दं। पूजयन्तं गरुडध्वजं जनार्दनं जनानन्दं जानकी वल्लभं जयं प्रणमामि सदा सत्य नारायणं मतः परं दुर्गमे विषमे घोरे शत्रुभिः परिपीडिते विविधा वत्सु दृष्टेषु नान्येष्वपि यद्भयं नामा एतानि संकीर्त्यम् ईप्सितं फल आप्नुयात् सत्यनारायणं देवं वन्देऽहं कामदं विभुं लीलया च तदं विश्वं येन तस्मै नमो नमः, येन तस्मै नमो नमः, येन तस्मै नमो नमः। एक पुष्पांजलि भगवते श्री सत्यनारायणाय नमः। चलो आप महादेव के ऊपर से देखो, ऊपर महादेव रखे। सब पार्टी वार्टी कर रही है, लेट आ रही है। महादेव की पूजा तो जमीने पर करथिन। नहीं, वो थाली में कर दो बीच में। थाली कहाँ छै? अच्छा, में बीच में जगह छी। सिखा देना कर यो, सिखा देना उठा कर बाम हाथ से एना कऽ पकड़ो, एक हाथ एना। ऐसे जैसे ये रखा है ना, ऐसे उठाया मैंने शिव जी को। ऐसे उठाओगे, अक्षत लगाइए ऐसे ढक के, ऐसे कोई देखे ना। एक वो हटा ना, कुछ काटा के रख लो ना बाहर। उसके बाहर रख लियो ना, ऊपर पकड़ रखो, कुछ उस रखो। हाँ हाँ, एक ये आपको ये एक उठाइए। ऐसे बाएं हाथ से ढक लो। और अभी उठाइए पहले। हाँ। हाँ, ऐसे अब उसको अक्षत ढक के, लगाओ। हाँ, ढक के ही अक्षत लगाइए, ढक के ही अक्षत लगाइए। अक्षते बोल दो ना। फिर वो बाएं लेफ्ट हैंड से, अक्षते राइट हैंड से उठाओ, लेफ्ट हैंड से ढकना है। अरे मुंह वाला, हाँ मुंह वाला, मुंह पर आई पर अक्षत लगाइए। हाँ। अरे वो मुंह वाला हटा दे ना। वहाँ तो हाँ ठीक है, देखो ये देखो, हाँ, अक्षत लगाइए। ऐसे लिया, ऐसे अक्षत ऐसे लगाया, ओम हराय नमः। अक्षत से लगाओ ना, लगाओ ना, ये महादेव का ही है ना, तो अक्षत से लगाओ ऐसे। महादेव का अक्षत ओम हराय नमः, ढकने रहो, शूलपाणे नमः, महेश्वराय नमः। सामने स्थापित करो, बीच में जगह बना ठाड़ करो, बीच में ठाड़ करो। हाँ। एकदम सीधा गाड़ के ठाड़ करो, खसरो दोष हो जाए। ढकने रहो, ठीक से गाड़ो। ऐसे ढकने रहो। हाँ, गाड़ो ठीक हटा से। दो, हटा दो, ऐसे करके गाड़ो ठीक से, बढ़िया से। हाँ सीधा रहे। ढका रहेगा लेफ्ट हैंड से। आप हो गया? हाँ, ऐसे सेफ नहीं खराब करना। हाँ, सेफ। हाँ, हो गया। अब बोले एक हाथ फिर ऐसे रखो, अच्छा छपने रहो, फिर अक्षत लिया, फिर अक्षत लिया राइट हैंड से, फिर ना कर कहियो श्री ऋषिक पतये नमः। ऊपर पूर्वश्व साम्ब सदाशिव यह आगच्छ यह तिष्ठ स्वप्रतिष्ठितो वरदो भव। आप घंटे बजाओ, जल लिया, अब हटा लो हाथ, हाथ हटा लो, हाँ बायां से लिया, जल लो। एतानि एतानि इसमें जल दो। हाँ जल दो। हल्का। अब वो सब यहाँ स्थापित कर लीजिए बेटा, वो सब स्थापित कर लिया आस पास में। एक हम लिए एना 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 कर, एना एना करना के छोड़ दो ना घंटे, एना कर दो, एना कर, एना इसी बगल में ऐसे स्थापित कर दो। एना कर ढकियो, ए हाथ से ढकियो, अब तो अच्छा ते दियो ना भगवान के। हां जैसे सब लाइक शिवाय नमः। स्थापित करो, ठाकुर इधर गए तो इधर लग में। हां ऐसे, हां चलो, हां वाह, आओ एक हाथ रखिए। वो गिरना नहीं चाहिए, देखो गिर रहा है, अगर गिरेंगे तो दोष होगा। हां ये वाला नहीं गिरना चाहिए, ये वाला भी नहीं गिरना चाहिए, ये वाला नहीं गिरना चाहिए। अब इसमें कैसे सीधा वही सीधा करो। अच्छा हाँ हाँ खड़ा करें सीधा। अच्छा दियो। हाँ अच्छा दियो, मामा से हाँ क्यों अच्छा दिया ना। भूर्वस्व साम्ब सदाशिव इहा गच्छ इहा तिष्ठ स्वप्रतिष्ठितो वरदो भव। फिर लिया गयो मनोर ज्योतिर्जुकता माजस्य बृहस्पतिर्जज्ञ इमं तनु वरिष्ठं जज्ञगुं सन्मन् दधातु विश्वे देवास इह मादयन् मामो प्रतिष्ठ। चलो भाई बजाओ, जल लिया, हिलाओ नहीं, हो गया बस, नहीं गिरेंगे वो। मैंने कितना तारीफ किया तो सारा तारीफ पानी मिला दिया, तो तारीफ कर गया तो सब पानी मिला दिया। चलो घंटी बजाओ। हाँ अब चलो, एक मनुलेपनम चंदन लगाओ, लगा। बढ़िया से लगाओ। हाँ लाल वाला लगाओ। एक लेपनम भगवते श्री सांब सदाशिवाय नमः। सब पे लगाओ। हाँ हो गया। अब मुट्ठी लेके ऐसा अक्षत लो। हाँ अक्षताश्च स्वश्रेष्ठ कुंकुमाता शोभिता मया निवेदिता भक्त्या ग्रहाण परमेश्वर। हाँ इदमक्षतं भवते श्री सांब सदाशिवाय नमः। एतानि पुष्पाणि पूर्वस्व सांब सदाशिवाय नमः। एतानि दुर्वादलानि दुई एता बेसिक दुई अब की करो रहता। एतानि दुर्वादलानि भवते श्री सांब सदाशिवाय नमः। हाँ एतानि बिल्वपत्राणि बिल्वपत्र त्रिदलं त्रिगुणाकारं तयो त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रिधायुधं त्रिजन्म पाप संहारं बिल्वपत्रं शिवार्पणं श्री सांब सदा शिवाय नमः। अर्जुन बेसी दियो ना की करो राइट होता है। दियो भगवान। त्रिदलं त्रिगुणाकारं ध्यान दियो पूरा बढ़िया से। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रिधायुधं त्रिजन्म पाप संहारं बिल्वपत्रं शिवार्पणं श्री सांब सदा शिवाय नमः। आ महादेव प्रसाद अलग से राखल छै ना प्लेट में राखल छै ना ओ वाला प्रसाद भऽ गेलै जल दिया। जे महादेव वाला प्रसाद बिहार देने छी से। एतानि गन्धपुष्पधूपदीप ताम्बूल यथा भाग नानाविध नैवेद्यादि भवति श्री सांब सदा शिवाय नमः। थोड़ा सा त्रिकोण लगा लेगा नहीं त्रिकोण में से चांद बसले ना महादेव वाला उसमें त्रिकोण लगा हुआ है। और वो वाला ये लाल वाला चांद ना त्रिकोण लगा लिया ना त्रिकोण है तीन कोण ना लगा ऐसे लगाते हैं। हाँ हाँ और तनी बिंदी के बीच में लगाओ। अच्छा तो बीच में बिंदी लगाओ ना ताकि मिल जाए तुम। हाँ बस बहुत ठीक है। अब आसमान का एतानि आसमन्यानि भवते सांब सदा शिवाय नमः। यो ते पुष्पाणि फूल दियो। तयो ध्यायेत नित्यं महेशं ललितगिरि गिरिहं चारु चन्द्रा वदंसं रत्ना कल्पो ज्वालांगं परशु मृग वरा भीति हस्तं प्रसन्नं पद्मा सीनं समन्तात् स्तुतिर्ममर गणेन व्याघ्र हृतिं वसानं विस्वाद्यं विश्वबन्धं निखिल भयहरणं पंचवक्त्रं त्रिनेत्रं नमः पार्वती पतये सांब सदा शिवाय नमः। चलियो हाथ में फूल दो सभी कथा सुनिए पर हवन करो। अहूँ सब फूल ललिए हाथ में और नमो भगवते वासुदेवाय जप चरित्र भाग चाहिए। कौन कौन जप कौन सा जप चलना चाहिए मन में? नमो भगवते वासुदेवाय ये मन में जब तक कथा होगी तब तक मन शांत मन से ये करते रहना। भगवान करके जप करो। तो सब फूल दादा बेटा सब दादा करेंगे फूल। नमो भगवते वासुदेवाय। थोड़ा फूल सब फूल दे दो। नमो भगवते वासुदेवाय। हमको सब दियो। घंटी रख दी। आप घंटी रख दियो हाथ जोड़ कथा सुनो। सब उठ दियो मन घर में सब। मेरे को प्रणाम करो अपने आप में रखो। अब दे देंगे। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरणं सर्वलोकैकनाथं वरहापीडं नटवरवपु कर्णयो कर्णिकारं बिभ्रद्भाषदकनककपिशं वैजयन्तीं च मालं रन्ध्राणां वेणुरधरसुधया पूरयन् गोपवृन्दे। वृन्दारण्यं सुपदरमणं प्राविशद्गीतकीर्तिः। श्री सत्यनारायण भगवान की जय। श्रीमन्नारायण नारायण नारायण भजमन्नारायण नारायण लक्ष्मी नारायण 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 वामन नारायण। श्री सत्यनारायण भगवान की जय। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। एकदा मुनयः सर्वे सर्वलोके हिते रता सुरम्ये देवी सारण्ये गोष्ठीं चक्रे मनोरमां तत्रान्तरे महातेज व्यास शिष्यो महायसा सूत शिष्यगणे युक्ता समायातो हरिस्मरन् तमायन्तं समालोक्य सूतं शास्त्रार्थपारगं नेमु सर्वे समुत्थाय शौनकादस्तबोधना सोऽपि तान् सहसा भक्त्या मुनिन् परं वैश्ववान् ननादण्डवद्भूमौ सर्वधर्मविदाम्बरः वरासने महाबुद्धिस्तते मुनिसत्तमः उवासत्सु मध्ये सर्वे शिष्यगणेवता तत्रोपविष्टं तं सूतं शौनको मुनिसत्तमः मधाञ्जलिरीमां मुम्बाज विन्यान्वितः। शौनकवाच महर्षे सूत सर्वज्ञ कलिकाले समागते केनोपायेन भगवन् हरिभक्ति भवेन्नृणां कलौ सर्वे भविष्यन्ति पापकर्म परायणा वेद विद्या विहीनाश तेषां श्रेय कथं भवेत्। प्रयासाध्यं सुकृतं शास्त्रे सुश्रुते दुज तस्मात् केऽपि करिष्यन्ति कलौ न सुकृते जना सुकृष्टेषु विनिष्टेषु प्रवर्ते पापकर्मणि समंसा प्रलयं सर्वे गमिष्यन्ति दुराशयां। यथा स्वल्पश्रमे अल्पवित्ते अल्पकाले सत्तमा यथा भवेन् महापुण्यं यथा कथय सूतनः यस्योपदेशः पुण्यं पापं वा कुरुते जनः स तद्भागी भवेन्मर्त्य इति शास्त्रे सुनिश्चितं। ज्ञानं सम्प्राप संसारे यः परेभ्यो न यच्छति ज्ञानरूपी हरिस्तस्मै प्रसन्न इव नेक्षते। ज्ञानरत्नेश्च रत्नेश्च परसन्तोषः कृन्नरः स ज्ञेयः सुमते नूनं नररूपधरो हरि। ऋतेन तपसा किं वा प्राप्स्यते वाञ्छितं फलं तत्सर्वं श्रोतुमिच्छामि कथयस्व महामते। त्वमेव मुनिशार्दूलं वेद वेदाङ्गपारगः त्वद्रतेन हि वक्तान्यो यतस्त्वं व्यासशासितः। सूतुवाच धन्योऽसि त्वं मुनिश्रेष्ठ त्वमेव वैष्णवाग्रणी यतः समस्तभूतानां हितं वाञ्छसि सर्वदा। शृणु यत्त्वया श्रोतुमिष्यते। नारदेनैव मुक्तः सन् भगवान् कमलापते स्वर्थे तथैवान्यं तक्षुस्वं समाहितः। श्री सत्यनारायण भगवान की जय। एकदा नारदो योगी नरानुग्रहकाङ्क्षया पर्यटन् विविधान् लोकान् मृत्युलोकम् उपागतः। तत्र दृष्ट्वा जनाः सर्वे नानादुःखसमन्विता नानायोनिसमुत्पन्ना नश्यन्ते पापकर्मभिः केनोपायेन चेतेषां दुःखनाशो भवेद्ध्रुवम् इति संचित्य मनसा विष्णुलोकगतस्तदा। तत्र नारायणं देवं शुक्लवर्णं चतुर्भुजं शङ्खचक्रधरं देवं वनमाला विभूषितं दृष्ट्वा तं देवदेवेशं स्तोतुं समुपचक्रमे। नारदुवाच नमस्ते वाङ्मनोतीता रूपायानन्त सत्तये आदिमध्यान्तहीनाय निर्गुणाय गुणात्मने सर्वेषामादिभूताय भक्तानामार्तिनाशिने। श्रुत्वा स्तोतं ततो विष्णुर्नारद प्रत्यभाषत। श्रीभगवानुवाच। किमर्थमागतोऽसि त्वं किं ते मनसि वर्तते कथयस्व महाभाग तत्सर्वं कथयामि ते। नारदुवाच मृत्युलोकजना सर्वे नानाशोकसमन्विता नानायोनिसमुत्पन्ना यस्यन्ते पापकर्मभिः। तत्सर्वं श्रोतुमिच्छामि कृपास्ते मयि। श्रीभगवानुवाच साधु पृष्टं त्वया वत्स लोकानुग्रहकाम्या यत्कृष्ट्वा मुच्यते मोहात् तच्छृणुस्व वदामि ते। व्रतमस्ति महापुण्यं स्वर्गे भूमि च दुर्लभं तव स्नेहाय मया विप्र प्रकाशीकृतेऽधुना सत्यनारायणस्येदं व्रतं सम्यक् विधानतः कृत्वा सद्य स्वं भुक्त्वा परत्मोक्षमालभेत्। तच्छ्रुत्वा भद्वाक्यं नारदः पुनरब्रवीत्। नारदुवाच किं फलं किं विधानश्च कृतं तेन व्रतोत्तमं तत्सर्वं विस्तराद्ब्रूहि कदा कार्यं तद्व्रतं। श्रीभगवानुवाच दुःखशोकादिशमनं धन्यधान्यप्रवर्धनं सौभाग्यसन्ततिकरं सर्वत्र विजयप्रदं यस्मिन् कस्मिन् दिने मर्त्यो भक्तिश्रद्धा समन्वितः सत्यनारायणं देवं यजेतुष्टो निशामुखे ब्राह्मणे बान्धवश्चैव सहितो धर्मतत्परः नैवेद्यं भक्तितो दधात् सपादं भक्ष्यमुत्तमं ब्रह्माफलं घृतं क्षीरं गोधूमस्य च चूर्णकम् अभावे शालिचूर्णं वा शर्करा च गुडं तथा सपादं सर्वभक्षामि एकीकृतं निवेदयेत् विप्राय दक्षिणां दधात् कथां श्रुत्वा च नेन सह ततश्च बन्धुभिः सार्धं विप्रेभ्यः प्रतिपादयन् प्रसादं भक्षेत् भक्त्या नित्यगीतादिकं चरेत् तस्तु स्वगृहं गच्छेत् सत्यनारायणं स्मरन् एवं कृते मनुष्याणां वाञ्छा सिद्धिः भवेत् ध्रुवं। विशेषतः कलियुगे अन्योपायस्ति न भूतले कथा सम्यक् प्रवक्ष्यामि कृतं येन पुरा द्विज। कश्चित् काशीपुरीवासी विप्राशीष निर्धन क्षुधा तृष्णाकुले भूत्वा सततं भ्रमते महिं दुःखितं ब्राह्मणं दृष्ट्वा भगवान् ब्राह्मण प्रिय व्रत ब्राह्मण रूप सन् प्रपक्षं द्विजमातर किमर्थे भ्रमसे विप्र मही कृत्स्नासु दुःखिता तत्सर्वं श्रोतुमिच्छामि कथतां यदि रोचते। विप्रुवाच ब्राह्मणोऽति दरिद्रोऽहं भिक्षार्थं भ्रमते महिम् उपायं यदि जानासि कृपया कथय प्रभो। यद्ब्राह्मणुवाच सत्यनारायणो विष्णुर्वाञ्छितार्थफलप्रदः तस्त्वं द्विजसाधूलं पृष्वतु मम यत्कृत्वा सर्वदुःखेभ्यो मुक्तो भवति मानवः विधानस्मृत्या यस्य विप्राभाख्य सङ्गतं सत्यनारायणो देव तत्रैवान्तर्धीयत ततः प्रातः करिष्यामि गतं मनसि चिन्तितम् इति सञ्चित्तविप्रोऽसौ रात्रौ निद्रां न चालवत् तेने बन्धुभिः सार्धं सतस्तव्रतमाचरत् सर्वदुःख विनिर्मुक्त सर्वसम्पत्समन्वितः बभूव स द्विजश्रेष्ठो व्रत्यायास्य प्रभावतः। ततः प्रवर्तकालस्य मासि मासि व्रतं कृतम्। ईसूतवाच एवं नारायणदेवात् व्रतं ज्ञात्वा द्योत्वं सर्वपापविनिर्मुक्तो दुर्लभं मोक्षमाप्नुयात्। व्रतं चेदतिता विप्र पृथिव्या सञ्चरिष्यति तदेव सर्वदुःखं हि नारायणस्य विनश्यति। श्री सत्यनारायण भगवान की जय। श्रीमन्नारायण नारायण भजमन नारायण यण लक्ष्मी नारायण नारायण यण वामन नारायण। सत्यनारायण भगवान की जय। एवं नारायणेनोक्तं नारदाय महात्मने मयापि कथितं विप्रं किमन्येन कथयामि ते। सौनकवाच तस्माद् विप्रवतं केन पृथिव्यां चरितं मुने तत्सर्वं श्रोतुमिच्छामि श्रद्धास्माकं प्रजायते। सूतुवाच श्रद्धं मुनयः सर्वे तस्मादेन कृतं भुवि एकदा स दुष्वरो यथा विभव विस्तरे बन्धुभिः स्वजने सार्धं व्रतं कर्तुं समुद्यताम्। एतस्मिन् काले काष्ठक्रेता समागतः वै काष्ठ संस्थाप्य विप्रस्य मन्दिरं ययौ। तृष्णाय पीडितात्मा स विप्रं दृष्ट्वा तथाविधं प्रणिपत्य द्विजं प्राह किमिदं क्रियते त्वया कृते किं फलमाप्नोति विस्त्राद्ब्रूहि मे प्रभु। विप्रुवाच सत्यनारायणस्येदं व्रतं सर्वेप्सितं प्रदं दुःखशोकादिशमनं सर्वत्र विजयप्रदं धन्यधान्यं सन्ततिकरं सर्वेषां सम्प्रदं यस्प्रसादान्मे सर्वं धन्यधान्यादिकं महत्। तस्तु तद्व्रतं ज्ञात्वा काष्ठकर्तातिहर्षितः अपोजनं प्रसादस्य भुक्त्वा तन्नगरं ययौ। सत्यनारायणं देवं। चिन्तयन् स्थिरमानस काशं विक्रीय नग्रे ताप्ते चादयद्धनं तेनैव सत्यदेवस्य व्रतं सम्यक् करोम्यहम् इति संचित्य मनसा काष्ठं कृत्वा तु मस्तके ततः प्रसन्नहर्दं हृदयं सुपक्वं कदलीफलं शर्कराघृतं दुग्धस्य गोधूमस्य च चूर्णिकं प्रत्येकं च सपादस्य गृहीत्वा स्वगृहं ययो ततो बन्धून् समाहूय सकार विद्वद्व्रतं पुनरवप्रक्षामि स्वद्यं मुनिसत्तमः। श्री सत्यनारायण भगवान की जय। आशीरुल्का मुखो नाम नृपति बल्लिनावरः जितेन्द्रियः सत्यवादी ययो देवालयं प्रति दिने दिने धनं दत्त्वा द्विजायं सन्तोषयन् सुधि भार्या तस्प्रमुग्धा च सरोजवदना सति सत्यव्रतं भद्रशीला सिन्धुतीरे करुणमुने एतस्मिन् तरे तत्र साधुरेका समागता वाणिज्यार्भणुधने रत्नादि परिपूरितां नावं सतावतत्तीरे जगाम तत्र प्रति तद्दृष्ट्वा तत्र देवतं सम्यक् प्रक्षं विज्ञापिता साधुवाच किमनं कुरुषे राजन् भक्त्युक्तेन चेत् सा प्रकाशं तत्सर्वं सुमिच्छामि साम्प्रतं। राजुवाच पूजनं कृते साधु विष्णुत्वं ते स तं च स्वने साधं पुत्रादि प्राप्ते मया। प्रत्युवाच ततो नत्वां राजानं ब्रह्म च साङ्गं कथमे राजन् पत्नी तत्करोम्यं ममापि सन्ति नास्ति सत्मे तद्ब्रवीम्यं। ततो विधान्तु राजा कथयामास तत्पदं राघो मुखार्पतं श्रुत्वा परं हर्ष्मात्मां ततो निवृत्त वाणिज्या सानन्दो गृहमागता भार्याणैकतं सर्वं व्रतं सन्ततिप्रदं तदा व्रतं करिष्यामि दामे सन्तति भवेत्। कस्मिन् दिवसे तस्य भार्या लीलावती सती गणयुक्तानं चित्ता भगवद्धर्मपरायणा पूर्णे गर्भे ततो जाता बालिका चाति निर्मला दिने दिने वर्धमाना शुक्लपक्षे यथास्ति ततो वणिपुस्ताया च जातकर्मादिकं चलन् नाम्ना कलावती चेति तन्नानामकरणं कृतं। ततो लीलावती प्राह स्वामिनं मधुरं च नाकरुष्मतं वे पुरायस्मृति सुत्तमा विवाह संयपस्याः करिष्यामि व्रतं प्रिये इति भार्या समाश्वस्या जगां नगरं प्रति दृष्ट्वा कन्यां ततः साधु नगरे बन्धुभिः मंत्रित्वा दूतं दूतं प्रेषयामास धर्मित विवाहा च कन्याया बलं श्रेष्ठं विचार्यं तेनागमस्तूतोऽसौ काञ्चनं नगरं यो तस्मादेकं मणिपुत्रं समादाय गतो हि स दृष्ट्वा तु सुन्दरं बालं मणिपुत्रं गुणान्वित ज्ञातिभिः बन्धुभिः साकं परितुष्टे सा दत्त्वान् साधुपुत्राय कन्यां विधि विधान्तो ततो भाग्यवशातेन विस्मृतं व्रतमुत्तमा विवाह सम्यक् शास्तेन रुष्टो भवद्विभुः तदा काले कृता निष्कर्म विशारदा वाणिज्यागतं शीघ्रं च माता सहितो मणि रत्नसारपुरे रम्ये गत्वा सिन्धु समीपता वाणिज्यं कुरुते साधु च माता श्रीमता स पुरी निर्माय नगरे चन्द्रकेतु नृपस्य च एतस्मिन् काले तु सत्यनारायण प्रभु बृहस्पतिज्ञामालोकं सापं तस्मै दत्तवान् स्वप्रवृत्ति वृत्कालं महदुःखं भविष्यति तस्मिन्नेव दिने राजो धर्मादाय तस्कर ते पटनायाता पृष्ठदेशं विलोक्यं तत्पश्चात् धावकान् दूतान् दृष्ट्वा भीतेन चेतसा धर्म संस्थापकत्वेव गता शीघ्रं दक्षिता ततो दूता समायाता यत्रास्ते सजुणवणि दृष्ट्वा धनं तत्र बद्ध्वा दूता बलिसुतो हर्षुक्ता धावमाना उचु नृपे समीपता तस्करो दो समानितो विलोक्य गाय प्रभो दीनागम शीघ्रं दृढबद्ध्वा तु ताभ्यो स्थापितव्ये महादुर्गे कारागारे विचारयन्। श्री सत्यनारायण भगवान की। श्रीमन्नारायण नारायण भजमन नारायण जय लक्ष्मी नारायण नारायण वामन नारायण। सत्यनारायण भगवान की जय। माया सत्यदेवस्य न स्पर्शतयोर्वच तस्यो धनं धनं राज्ञ गृहीत्वां चन्द्रकेतुना तस्यापास्तयोर्देहे भार्या च दुःखिता भवत् चोरेणा प्रहत् सर्वं गृहे यक्षिस्तं धनम् आदिव्याधिसमायुक्ता क्षुत्पिपासादिपीडिता अन्नचिन्ता परा भूत्वा भ्रमते च गृहे गृहे तथा कलावती कन्या भ्रमते प्रतिवासरम् एकस्मिन् दिवसे रात्रौ क्षुधार्थं द्विजमन्दिरं गत्वा पश्यत् व्रतं तत्र सत्यनारायणस्य च उपविश्यं कथां श्रुत्वा वनं साम्प्रार्थ्य वाञ्छितं प्रसादं भक्षणं कृत्वा ययो रात्रौ गृहं प्रति ततो लीलावती कन्या भर्त्यामासितामृशं पुत्री रात्रौ स्था कुत्र किन्ते मनसि वर्तते द्विजालयं प्रति मातर्दुष्ट वाञ्छितत् सिद्धिदं तत् श्रुत्वा कन्निका वाकं व्रतं कर्तुं समुद्यता संस्था सा वाणिगर्भाया सत्यनारायणस्य इतिं देवं वरं याचे सत्यदेवं पुनः पुनः व्रतेन तेन तुष्टोऽसु सत्यनारायण प्रभु दश्यामा स्वप्ने हि चन्द्रकेतुं नृपोत्तमं वन्दनां मोचय प्रातर् वणिजो नृपसत्तमा देय धनस्य तत्सर्वं विद्युक्तं हतस्य ततः प्रभातसमये राजा च स्वजनेन सह। उपविश्यं सभा मध्ये प्राह प्रौढजान् प्रति बद्धो महाजनो शीघ्रं मोचित्वं मणिसुतो इति राज्ञोपच श्रुत्वा मोचित्वं महाजनो महानीय समानीय नृपस्याग्निप्रोचस्ते विज्ञान्विता आनीतो दोपणिपुत्रो मुक्तो निगतबन्धनात् ततो महाजनो नत्वा चन्द्रकेतुं नृपोत्तमं राजा पणिसुतो वीक्ष्य प्रोवाच सादरं वचः देवात् प्रातं महदुःखम् इदानीं नास्ति देवयं शुक्लाम्बरधरो शीघ्रं सभा मध्ये समागतो ततः नृप्रः श्रीमान् स्वर्णरत्न विभूषणे पुरस्कृत्य मणिपुत्रो वत्सापणिसंवृतं प्रोवाच ततो राजा गच्छा साधो निजाश्रमं राजां प्रणिपत्याहं गन्तव्यं त्वत्प्रसाद। श्री सत्यनारायण भगवान की जय। सूतुवाच यात्रा कृत्वा ततः साधु मंगलाचार्य पूर्विकां ब्राह्मणाघं दत्त्वा सहर्षं नगरं यो यद्दूरे गते साधो सत्यनारायण प्रभो जिज्ञासां कृत्वा साधो किमस्ति तरुणो तव ततो महाजनो मत्तो हेल्या च प्रहस्य च कथं पुच्छसि भो दण्डिन् मुद्रां किं लब्धुमिच्छसि लतापत्रादिकं चैव वर्तते तरुणो मा निष्ठुरं च वचः श्रुत्वा सत्यं भवतु वचः। एवं मुक्तां गतः शीघ्रं दण्डी तत्समीपतः तद् गते दण्डिनी साधुश्च कृतनित्यकृतस्तदा कृतस्तदा उदितां तरणिं दृष्ट्वा विस्मयं परमं यो लतापत्रादिकं दृष्ट्वा मुष्टो तन्पदाद्भुवि लब्धसंज्ञो वणिक्पुत्रः तश्चिन्तान्वितोऽभवत् सान्तव्यं तं वृषं साधु वचने चेदमब्रवीत् किमर्थं कुरुषे शोकं सापो ततश्च दण्डिना जमातुष्वचः श्रुत्वा तत्राकाशगतस्तदा दृष्ट्वा तु दण्डिनं भक्त्या नत्वा प्रोवाच सादरं मया दुरात्मनं देवं मुग्धेन्तं माया यदुक्तं तद्वचो नाथ दोषं मे क्षन्तुर्महर्षि यतः परहिता सर्वे क्षमासारा हि साधव। पुनः पुनस्ततो नत्वा रुरोद शोकविह्वल तमुवाच ततो दण्डिं विलपन्तं विलोक्य च मा रोदि शृणु मे वाक्यं मम पूजा बहिर्मुख ममावज्ञाय दुर्बुद्धे दुःखं लब्धं दुःखं मुहुर्मुहुः तच्छ्रुत्वा मद्वाक्यं स्तोतुं कर्तुं समुद्यता साधुर्वाच त्वन्माया मोहिता सर्वे स ब्रह्मा श्रीदिवोकस ना जानन्ति गुणं रूपं तवाश्चर्यं मिदं विभो मूढोऽहं प्राकथं जाने मोहितस्तव मायया प्रसीद पूजिष्यामि यथा विभव विस्तरे पुत्रं वित्तं च समृद्धिं पाहि मां शरणागतम्। श्रुत्वास्तादिवाक्यं प्रतिष्ठो जनार्दनं पंचपांसतं दत्त्वा देवान्तर्धीयत कृपया सदेवस्य सफलं मानतं मम इत्युक्तां स्वस्नेहार्णं पूजां कृत्वा यथाविधि हर्षेण महता साधु प्रणायास्य करो तदा नावं सम्बाह्य वेगेन स्वदेशं तन्मागता ततो वाच मातरं प्राह पश्य वत्स पुरी मम दूतस्य प्रेषयामास निजवित्तस्य रक्षकं ततो सो नगरं ज्ञात्वा गत्वा साधुर्भार्या विलोक्य च प्रोवाच वाञ्छितं वाक्यं नत्वा बन्धाञ्जलिस्तदा तटे तु नगरस्य सेव जमात्रा सहितो वणि आगतो बन्धुवर्गेश धने बहुविधे तदा दूतं श्रुत्वा दूतस्तद्वाक्यं माहर्षायुता सतिः सत्यपूजां ततः कृत्वा प्रोवाच तनुजां प्रति रज्जामि शीघ्रमागच्छं साधु सन्दर्शनाय च इति मातृवचः श्रुत्वा गतं कृत्वा समाप्य च प्रसादं परित्यज्य गत्वा सापिं प्रतिं प्रति तेन तुष्टो सत्यदेवो भर्तारं तरणीं तथा सहट्टं च धने सार्धं जले तस्मिन् निमज्जते तथा कलावती कन्या नावलोक्यं निजं पति शोकेन महता तत्र रुदन्ती चास्मद्भुवि दृष्ट्वा तथाविधं कन्या न दृष्ट्वा तत्पदं तदिं भीतेन महता साधु किमाश्चर्यं विदं त्वति विचिन्तमास्ततो सर्वे विस्मयाद् भय विह्वला ततो लीलावतीं साध्वी दृष्ट्वा च विह्वला सती विल्लापाति दुःखेन भर्ता चेदमब्रवीत् न जाने केन देवी इत्युक्ता बिल्लापाते तत्रे ते स्वजनेन सा ततो लीलावती कन्या क्रोडे कृत्वा रुरोध च तदा कलावती कन्या नष्टे स्वामिनि दुःखिता सज्जनो वणिक् अतिशोकेन सप्तचिन्तस्य मासाधन्विता इति हृतो हि सत्यदेवेन जमाता सत्यमाया सत्यपूजां करिष्यामि यथा विभव विस्तरे इति सर्वान् समाहूय कथयस्य मनोरथं दत्त्वा च तत्पद्भूमौ सर्देवं पुनः पुनः ततस्तुष्टः सत्यदेवो गगनाद वाणिजं प्रति जगाद वचनच्छेद नैवेद्यावमन्य च आगतां स्वामिनं दुष्ट मतो दृष्टो भवत्पतिम्। अहाँके लेल भरि दिन। गृहं गत्वा प्रसादस्य भुक्त्वा चायाति चेत् पुनः क्षिप्रं तदागतं गृहं गत्वा प्रसादं प्रतिगृह्य च अपस्य पुनरागत्य वादिनाभिजनेन स ततः कलावती तुष्टा जगाद पितरं प्रति एहि तात गृहं याम्यो विलम्बं कुरुषे कथं तच्छ्रुत्वा कन्निका वाक्यं सन्तुष्टो बुधवणिक्सुतः पूजनं सत्यदेवस्य कृत्वा बहुविधान्त धने बन्धुजने सार्धं जगाम निजमन्दिरं मासि मास सङ्क्रान्त्यां पूजा कृत्वा यथाविधि यः लोके स्वं भूत्वा चान्ते सत्त्वं यो अथ चान्न प्रोक्षामि स्वद्धं मुनि सत्त्वा प्रेषु सत्यनारायण भगवान की जय। श्रीमन्नारायण नारायण नारायण भजमन नारायण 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 लक्ष्मी नारायण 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 वामन नारायण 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 सत्यनारायण भगवान की जय। आशीतवंशध्वजो राजा प्रजापालन तत्पर प्रसादं सत्यदेवस्य त्यक्त्वा दुःखमवापस एकदा स वनं गत्वा हत्वा बहुविधान् मृगान् आगत्य वटमूले च दृष्ट्वा सतस्य पूजनं गोपाः कुर्वन्ति सन्तुष्टा नृत्यगीतपरायणा राजा दृष्ट्वा दर्पेण नागतो ननाम स ततो गोपगणा सर्वे प्रसादं नृपसन्निधो संस्थापनागत्य भुक्त्वा सर्वे सम्प्रतं तत्प्रसादं परित्यज्य राजा दुःखमात्मान् तस्य पुत्रशतं नष्टं धन्यधान्यादिकश्च सत्यदेवं तत्सर्वं नाशितं मम निश्चितम् अस्ति तत्रैव गच्छामि यत्र देवस्य पूजनं मनसेति निश्चिन्त्य ययो गोपालसन्निधो तत्सो सत्यदेवस्य पूजां गोपगणेश भक्ति श्रद्धान्वितो भूत्वा चकार विधिना नृप तत्र तस्य प्रभावेन धनपुत्रान् भूवत् यः लोके स्वं भूत्वा चान्ते सत्प्रम्यो श्री सत्यनारायण भगवान की जय। श्रीमन्नारायण नारायण नारायण भजमन नारायण नारायण लक्ष्मी नारायण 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 वामन नारायण नारायण सत्यनारायण भगवान की जय। भगवान लाओ जल्दी साहब लेट भेज जाए यार। छियै ने ओतै। पता है साहब वहाँ देखो इधर से कथी? अपना ठाम प्राय लोग कम करै छै। अरे कनि ध्यानसँ, तोरे पर हमरा विश्वास है, बुझलक कि नहि? कनि ध्यान। हमरो बड़ विश्वास रहे, आ ई छेड़ देले पूरा में। ना। बहुत विश्वास रहे। ना, ई नहि कऽ सकैए। नहीं, से कोशिश है एकदम। छै बेटा, कनि चल लाओ तो। चलिए। अरे वाला एते टाके यौ दियौ बीच में। बौआ, उएह छै, राखू। ओटा दूटा पाछा कर। हटा दे, थाली हटा ले आप ओहिठाम से। ई जल सब हटा दे ना। ओटा ओटा दियौ, ओटा दियौ। ओ बड़ा थाली। ओ बड़का थाली हटाउ ने, पाछा कऽ लिअ, पाछा पाछा कऽ लिअ। हँ, एकरा ई भगवान दऽ दियौ। ई ओ सब बनायल छै सबटा। हम दियौ, निकालियौ प्लेट में। हाँ, दोनों एक ही में कर लेना, ठीक है ना? आवाज वाला तो आएगा नहीं। यहाँ देखो, हाथ जोड़। लिअ ने। हमरा की दै छै? हम अथी नहि ने, प्लेट में निकालू ने संग। सबटा एकटा थारी मे, एकटा थारी मे। किछु तऽ अहाँ करबै कि नहि? एकटा थारी मे दो ने सबटा। थारी दहु ने पहिले। या अरिया छै तऽ अरिया, या टोपिया छै तऽ टोपिया। कनि कनि आबै। अरे, उसमें नहीं है टोपिया, बेसी मात्रा में भऽ जेतै ने ओ। हाँ, कनि निकालू, बेसी निकालू। आ घी 1 किलो। गंगा जल छींट। अहीं टा मानै छी हमरा, बुझाइए। इसमें ऐसे छींट। हाँ, भेलै। भैया, गंगा जल ले। ओ की छियौ? धूप छियौ? ओ की करबै हम? हम तऽ वएह बीच में दऽ दियौ। एकटा फाड़ लेने। सुन न, कनि सामग्री लऽ लिअ, गाछी मिला कऽ बीच में कनि राखि दियौ, कनि मुँह धोए के। आइ काल्हि मुँह पर कऽ देबै तऽ कतौ दियौ। अहें जाउ कनि। पंडित जी की बजे। हँ देखऽ, ओहि थारीमे होइते छौ तू। कर्पूर दियो। कपूर लऽ लिअ। कैंची है? कर्पूर आमक लकड़ी। ये कपूर था ना, इधर नहीं है दूसरा कर्पूर है ना, उसमें कर्पूर का निकाल के कहते हैं। शुरू में शुरू। शुरू शुरू। शुरू लऽ तो। एके डालो ना। एगोटा सामने जेतै एगोटा। आओ आओ। बुआ है वो छोटू, वो हटा दे, वो हटा। ए छियौ। तऽ घी निकालो एकटा कटोरी में। लिए। कटोरी में एकटा घी निकालू। एकटा और होइते, एकटा लग हेतै। ठीक है, एक जुगाड़ सब एक दियो आरो एक शुरू आरो छलै ने। अरे कोनो एकोटा हवन सामने दऽ दे, एकटा और देबै। हटा ने सब, ठंड नहि। ठंडा लगै छ? हँ? हट, मारे थकने हम अखन ओकर गर्मी नहि लगतौ ना। इधर पकड़ हाथ में। निकालो ना अथी। दहिना हाथे लोक लै छै। घी। कटोरी घी निकालू। ए बैसो, हम बैसो। ये ले। घी छै ई। हाँ बैसो, तुम हाथ लगाओ एहिमे, जेना ओहि दिन केने रहियै अपन। एहि पर राखू, एहि पर राखू, एहि पर राखू ना, एहि पर केने नहि रहियै ओहिमे। माचिस दऽ तू। माचिस। अहाँके बैठ लग। यौ प्यारे लगबै पंडित जी। पंडित जी एते मोटा गेलै बेटा, रुक। खा खा कऽ। पहले वो जलाएंगे ना, तब ऐसे रखोगे। हाँ जलाओ। जलाओ ना कपूर। दहिना हाथे दहिना। राइट हैंड से। ये ओम जलवे लोग वज्रमन ओम अग्नि दूतम पुरोदधे हव्य वाह मुप रुगे देवा दुहाग आशा दया दिह दो बीच में अग्निम दो छोड़ दियो। आवाहयामि स्थापयामि गंधाक्षत आपने धक्का नहीं मारियो। गंधाक्षत पुष्पाणि फूल में चांद लगा अक्षत लगा गंधाक्षत बाहर में दियो। गंधाक्षत पुष्पाणि अग्नि लो। भगवती श्री अग्नि नमः। बाहर this, बाहर हाँ समझियो। चलो एकरा दक्षिण दिशा लगाओ। इमला दक्षिण। या या लिया और लिया। दोनों हाथ लगा लिया ना, तुमने के हाथ आ लिया। हाँ दक्षिण वाली मार ए दिशा लगाओ। पश्चिम वो दिशा लगाओ। हाँ लो घी लो। तीन बेर अग्नि से स्पर्श करा के पृथ्वी से स्पर्श करो। दोनों आदमी पकड़ ले। हाथ लगाओ। हाँ पृथ्वी से स्पर्श करो नीचा। दुबराई दुबराई दे दी सब मिलकर। यानी गरम हो लो। कारीगर से पूछते हैं इतने का भेज दिए कि जो पंखा धो दिए। हां ए वो कम से कम धुआं तो निकल। ये नहीं निकलते धुआं, यो धुआं नहीं निकलते। हां हां देखलिए धुएं ला हवन होय छै। निकल जेतै। ले चला देबै। ठीक এটা এটা दोना दिया कि चांदी दिया प्रोटीन ला। है दिया। प्रोटीन पात्र एक छोटा दोना दिया ना कि है। चलो ले हे भ गेलो। ले। हाँ बुआ रे भाई जी के सटा के रखी है ताकि वो गर्मी से सुख गर्मो करते। ये बेटा दोनों हाथ लगा लीजिए। ओम भू स्वाहा दियो में ओम भू स्वाहा एक एक बूंद में दो दियो एकदम भू। हाँ फिर लिया ओम भुव स्वाहा एकदम भुव ओम स्व स्वाहा एकदम स्व ओम प्रजापते स्वाहा एकदम प्रजापते छोटा में दो देखी तो में दिए ओम अग्नेय स्वाहा एकदम अग्नेय ओम सोमाय स्वाहा एकदम सोमाय ओम भूमाय स्वाहा इदं भूमाय ओम बुधाय स्वाहा इदं बुधाय ओम बृहस्पते स्वाहा इदं बृहस्पते ओम ओइ में जे हाथ छुआबै छै मतलब ओकरा धोबै छियै बुझलियै कि घी नहि चुआबऽ के छै। चुआबऽ के होइ छै घी। अरे इदम में माने ई हमर नहीं हुनकर छै। हां चलू। हां की कहलियै हमरे बिसरा देलहुँ अहाँ। बृहस्पति बृहस्पति भऽ गेलै ने। इदम शुक्राय शुक्राय स्वाहा इदम शुक्राय ओम सहस्राय स्वाहा इदम सहस्राय ओम राहुवे स्वाहा इदम राहुवे ओम केतवे स्वाहा इदम केतवे। आब ओहिमे नहि देबै ठीक छै। ओम गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहम जान गणपतिमातुं दासकृतं मा गं गणपतये स्वाहा। ओम अम्बे अंबिके अंबालिके नमानयति कर्षणा ससत सुखस्पदकां कां पीलवासिनीं ओम अम्बायै स्वाहा ओम अंबिकायै स्वाहा ओम अंबालिकायै स्वाहा। गुलाय आनै छी न गुलाय काटि नहि जेबै तखन काटि दै छी हां मिला दू सबटा ओहिमे हो सबटा और की सब दियो दियो बेटा चाकू लाओ बेटा। मम्मी चाकू मम्मी मम्मी चाकू चाकू दो तो दो लगा गर्मी हटा दो हटा दो हटा दो और दे चाकू दे दो हटा दो हटा दे ये अपने भागते पास आओ गर्मी लगते भाई मान लो ना। यो सामने फिर पानक पात अंदर दी ना पानक पात की साइड तक बंद चला पानक पात दे भेज दो पूरा मिला ले सामने मिला लो ऊपर से बढ़िया से ये बाबू एक लकड़ी डालो उसमें ये लकड़ी है ले लकड़ी दो अरे लकड़ी छे ना सामने हां दियो ना ए में कोई नहीं आराम से दियो हाथ बचा कर। अरे दो हां এটা आरती जे छै ना ओ करना पान पात दियो ओ एना दऽ लेकिन हां पान पात तोड़ दे तो आरती कते दियो एक बेटा दियो आ दूटा पान पात दियो आ दूटा पात हिनका दियो लो यहाँ लो हम दे दै छी लो हमरा दियो ना पान पात कलावा का बच्चों सुपारी सब होइ छै बुझलियै सब दिल्ली वाला मे करै छै सुपारियो अपना मे कोन होइ छै किया तऽ काटि कऽ फेर भरल यऽ कोन के लिए। चलू आप तोड़ दीजिए नहीं नहीं हाँ बुआ अथी लगा सामग्री धरा के एगोटा घी देतै। अरे हे ओम मा एना लगा के हम खा के हां बेसी एक और जना होइ छै। अरे हे ओम मा गणानां त्वा गणपति गुं हवामहे प्रियाणां त्वा प्रियपति गुं हवामहे निधिनां त्वा निधिपति गुं हवामहे वसो मम आहं जानकमां जातकृतं मा गं गणपतये स्वाहा स्वाहा। अम्बे अंबिके अंबालिके नमानयतिकर्षणा ससतु सुभद्रं काम्बीलवासं अम्बायै स्वाहा। ओम अंबिकायै स्वाहा। ओम अंबालिकायै स्वाहा। हरिः ओम वा सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपाद भूमिगुं सर्वतस्त्रसंगुलं स्वाहा स्वाहा। इधर ध्यान दो। स्वाहा। एतावांश महिमा दोजायांश पुरुषः पादो सुसुतांश पादसां तन्वे स्वाहा। श्रीपादोर्दोदे पुरुषः पादो शेहा उत्पतो विकुण्ठग्रामसासनामस्तवे स्वाहा। ततो वीराजाय वीराजो दिगूर्धः सजातो तस्मात् भूमतो पुरः स्वाहा। तस्माद् सरोदृशः सामान्य जगणे छन्दा पुंसिरे तस्मात् तस्मादायत स्वाहा। तस्मात् स्वागायन्ते चोभयात् गावो जगणे तस्मात् तस्मादातादावय स्वाहा। तं जगं वैदिके प्रोक्षण पुरुषं जातमपाते देवाय साध्यार्गचै स्वाहा। तत्पुरुषं दरुदुर्वैदाप्रकल्पनमुखं कुमशासीतं बाहुकमरूपादावचेते स्वाहा। ब्राह्मणसुखमासीत् बाहुराजन्यर्कौर्पश्यद् वैश्यपद्मां सुजात स्वाहा। चन्द्रमामन सुयाक्षो सूर्योजात सूताद्वाष्पामुखाट्रिनिजायत स्वाहा। नाभ्या आसीदंसकं शेषोद्योः सन्तपद्भ्यां स्वाहा। तत्पुरुषेण विघादेवायकं सन्तोषासीदाजं ध्रीवैद्मसन्तभि स्वाहा। सतास्यासं पद्यसप्तधागता देवायकं तन्माना अब्दं कृपं विष्णु स्वाहा। यज्ञेन महितं देवास्तान् निर्माण ब्रह्माण्डाशन्नदेहनागं महिमाना ससन्त्यत्र पूर्वे साध्या सन्ति देवाः स्वाहा। नमस्ते रुद्रमन्यवतो दिग्वे नमः बाहुभ्यामुते नमः। यादेव स्वाहा यादेव विश्वातम घोरा पापकर्तां स्वासत्वाय स्वाहा। यामि गुं गृहसन्तहस्ते विवस्ते विश्वां कुरु माहि गुं श्री पुरुषं जगतस्मिन् जगत स्वाहा। शिवे वसात्वागे साक्षावदावसिधान सर्वमिचलक्ष्मं सुनास्त स्वाहा। अद्भुतदेवता लक्ष्मो देवो विजयं सर्वाजं सर्वास्यात्मानुराजी पराश्व स्वाहा। असुरस्ताम्रत्मप्रोष्मङ्गलः ये चेन भूतार्दो दिक्षुता सहस्रभिखाग्निः स्वाहा। असुरोपस्थिते नीलग्रीवो विलोहितौ तेन गोपा दशं दहार सदृशो मृगात्म स्वाहा। नमस्तु नीलग्रीवाय सहस्राक्षामि स्वतो सत्मानं तेभ्यो नमः स्वाहा। सर्वधर्मस्तु योरातन्यो जामयास्ते प्राता भूत्वा स्वाहा। विसंगदेहि स्वाहा। नादेहि किंदृष्टमस्ते बहुते तत्मक्षिता परिभुज स्वाहा। परिदेहि मानो महाकुर्मानो क्रमानो स्वाहा। मानस्तोते तमेमान आयुष्मानो भूतमान स्वेस्मृता मानो वीरानुपान भद्रपुत्र संदिता हवाभय स्वाहा। तत्पुरुषाय महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् स्वाहा। हरे ओम मा हिरण्यवर्णां हरिणं सुवर्णतस्प्रजां चन्द्रामणिं लक्ष्मीं जातवेदो मावः स्वाहा। वामावः जातवेदो लक्ष्मीं पुरामणिं विश्वामणिमिन्द्रियं धामश्वं पुरुषाणां स्वाहा। अश्वपूर्णां मध्याहस्तिनाथ प्रोदर्शं देवीं उपवेशमां देवीं तां स्वाहा। चन्द्रां प्रभासशालं दृक्षं लोके देवीं सारतारां तां पद्मिनीं परमां प्रत्यरसुर्मे नस्तां त्वां प्रणोमि स्वाहा। आदित्यवर्ण तपसो जातः वनस्पतिः पक्षोज्ज्वला तस्य स्फुलान्तं सानुदन्तो या अन्तर्याश्वाय पृथ्वी स्वाहा। उभे देशका कीर्तिस्मनास प्रादुर्भूतो स्वासं कीर्तिमुदिन्दात्मे स्वाहा। सुत्वाशमलां देशां लक्ष्मीनाशां महोदेव संसारं स्वाहा। अन्तर्द्वारं दासां नित्यकुशां प्रेषिणीं ईश्वरं सर्वभूतानां तमेहोपै स्वाहा। मागुंतिं भाजा सत्यमशिवं पशुनां रूपमनस्य महिश्री सिद्धां स स्वाहा। राधाभूतां महिषं भवकर्मस्य भाषमेकुले मातरं पद्मावति स्वाहा। आपर्षन्तु स्निग्धानि सत्रश्वेग्रेणि च देवी मातरं शं भाषमेकुले स्वाहा। आद्रापुष्कारिणि पुष्पे पद्मावति चन्द्रां हिरण्मयी लक्ष्मी जातवेदो मावः स्वाहा। आद्रायं कारिणि विष्णु स्वर्णां मातरं सूर्यां लक्ष्मी हिरण्मयी लक्ष्मी जातवेदो मावः स्वाहा। तां मावः जातवेदो लक्ष्मी ज्ञानं यस्यां हिरण्यं प्रभूतं गावो दासुस्मिन् प्रधानं स्वाहा। या शुचि प्रेतो भूता दूताया सुक्तं पद्मतस्य कामासतं दुटे स्वाहा। पद्मान्ने पद्म पद्मपदे पद्मश्री पद्मदायताशि विश्वप्रिय पद्मनुकूले पद्म पम पाद पद्मपदे मयि सन्निधत्स्व स्वाहा। पद्मान्ने पद्म उरु पद्माक्षि पद्म संभवे तन्ने भयसि पद्माक्षि येन सौख्यं लभामि स्वाहा। अस्वदायि गोदायि धनदायि महाधने धनं मे सुतां देवी सर्वकामास्देहि स्वाहा। पुत्रमौत धनं दानं हतस्वास्तु हतस्वा अस्परि रथं प्रजानं भवसि माता आयुष्मन्तं करोमि स्वाहा। धनमग्नि धनं वायु धनं सूर्यं धनं वसु धनं विद्यां बृहस्पति वरुणां धनमश्विना स्वाहा। वैनतेय सोमं विभो सोमं विभुवत्तः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः स्वाहा। न क्रोधो न च मार्गस्य न लोभो न स्वामदिं भवन्ति पुण्यानां भक्ताः सुखदाम्नां स्वाहा। सरसिजनये सरोजहस्ते धवलतरांसु गन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद। मय्यं स्वाहा। विष्णुपत्नीं क्षमां देवी माधवी माधवप्रियां लक्ष्मीं प्रियसखीं भूमि नामाच्युत वल्लभां स्वाहा। महालक्ष्मी धीमहि विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा। आनन्दः कर्दमा श्री बोलना मुझसे। श्रियपुरा पुत्राश मयि श्री देवी देवता मदा स्वाहा। रोगादि दारिद्र्यं पाप क्षुद्धपमृतवः भयशोकमनस्तापा न सन्तु मम सर्वदा स्वाहा। श्रीवत्सस्वमायुष्मारोग्य मा विक्षन्तुं शुभमानं मन्यते धनं धान्यं पशु बहुपुत्रा पुत्रलाभ सत्संवत्सरं दीर्घमायु स्वाहा। चलो आप अथी पर दियौ, अब अहाँ सामग्री दऽ दियौ, अहूँ सामग्री दियौ। दो सामग्री दे, दोनों बीच में रखो ऐसे, तीन उंगली से, उंगली स्वाहा। से नहीं। स्वाहा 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 जोर से बोलो। स्वाहा स्वाहा। अरे इधर देखो। स्वाहा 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 स्वाहा। ठाढ़ भऽ जाउ दुनू ठाढ़, सामने लऽ कऽ ठाढ़ भऽ जाउ, जेना सिकंदर ओकरा दिस कऽ कऽ यहाँ खसेबाक छै। ठाढ़ भऽ जाउ। हाँ, एना अपना दिस कऽ कऽ दुनू टा हटा लिअ, एना अपना दिस कऽ कऽ कहियौ स्वस्ति कृते। उठा के स्वस्ति कृते। अहाँ व्रत केने छी, अहूँ लऽ लिअ हाथमे लेप पर, जे व्रत केने छी लऽ लिअ हाथमे। स्वस्ति कृते षष्ठी कृते स्वाहा। छोड़ दियौ, लऽ लिअ। आब शुरू एकटा राइट हैंड में शुरू लऽ कऽ एना कऽ पकड़ू, एकर नीचा शुरू रहतै। दर्द पकड़। हाँ, बीच छोड़ दियौ, अहाँ नहि बेटा, ई रुक जाओ, ये पकड़ो। शुरू के लिए, शुरू के जना सिखल रही ना, एना के पकड़नाइ, गोला के राखू अपन शुरू के ऊपर। शुरू में और घी शुरू डालो। लगाओ। नहीं, अखन घी नहीं। अच्छा, उधर ऐसे शुरू दो। हाँ, शुरू, हाँ, शुरू पे राखू गोला के। हाँ, ऐसे ऐसे। हाँ, ये कहो सब। हाँ, ओइ मूर्धा मूर्धा गन्धिहो अरतिम पृथिव्याम वैश्वानर मृतम आजात अग्निम कविगुं सम्राज मथितिम जनानम माशानम पात्रम जनयंत देवाः स्वाहा। छोड़ दीजिए, छोड़ दीजिए, बस छोड़ दीजिए। हाँ, चलो आप बामा हाथ पे शुरू पकड़ू आ दाहिना हाथ से कटोरी के एना घी दऽ लिअ, कनी गरम कऽ लिअ घी के, हाथ बचा कर, हाथ बचा कर हल्का गरम कऽ लिअ। यहाँ कऽ लिअ, हाथ भऽ जेतै, भऽ गेलै। भऽ गेलै। हाँ, आब शुरू के उल्टा करू, बामा हाथ से शुरू पकड़ू। हाँ हाँ, लेफ्ट से शुरू पकड़ू, उल्टा करू। हाँ, एना एहि पर धारा बना के देबै, ठीक छै? एना सीधे नहीं, हाँ, एना उल्टा करू शुरू के। हाँ, कहियो बसो हो, कनि कनि बूंद बूंद दियौ। बसो हो पवित्रमसि सतधारम, बसो हो पवित्रमसि सतधारम, बसो हो पवित्रेण सतधारेण सुप्वा काम पुरुषः स्वाहा सर्वमयी पूर्णगुण स्वाहा सर्वमयी पूर्णगुण स्वाहा सर्वमयी पूर्णगुण स्वाहा। बोलिए भगवान की जय। चलो आरती लाओ। आप कनी सुनू, सुन के कनी ओमे भस्म भऽ गेल हेतै ना, कनी भस्म लगाओ। ओकर नीचे लगाओ। तो भस्म हो गेल छै, भस्म। अरे भस्म बेटा जल गया यहाँ। हाँ से हाँ। लगाओ उसको भस्म। यहाँ उल्टा करो, कनी देखो ठंडा होने दो। अरे कहाँ? अरे ठंडा होने दो, रखो लेफ्ट हैंड में रखो उसको, सुन को लेफ्ट हैंड में रखो, अरे ठंडा हुआ दियो। हाँ, ये अंगूर लगा, ठंडा हुआ दियो, पाइप में। ये उठा लिया, बामा हाथ तक उठाओ, सुन। ये पकड़। हाँ, एना दहिना ए वाला अंगूर लगा, यो त्रायुखम, अहूँ लगाओ। तू भी लो। त्रायुखम जमदग्ने, जमदग्ने, हाँ, इति ललाटे, ललाट में लगाओ। हाँ, कस्य पस्य कह लिया, कस्य त्रायुखम इति ग्रीवायाम, गला में। हाँ हाँ, यद्देवेषु तन्नो अस्तु त्रायुखम इति दक्षिण बाहुमूल, दक्षिण में लगा लो, दक्षिण इस तरफ। हाँ, बस हो गया। चलो अब सबको थोड़ा थोड़ा दे दो, सब लगा लेंगे। ऐसे आई पाउडर लगा दो उसमें, सबको थोड़ा थोड़ा हो जाएगा। तो आरती करो। चलिए लो। रख दे उसको ठंडा हो। मंत्र आरती करो, जल्दी जल्दी आरती करो। जल्दी आरती दे। बेटा एक आप नीचे बैठ के आरती चलाओ, दोनों लोग नीचे बैठ के आरती चलाओ। बेटा कहीं लकड़ी लकड़ी से चारों कात गोला के चारों कात लगा दो, लकड़ी लकड़ी बचा हुआ है ना, इसको गोले के चारों तरफ लगा दो ताकि वो जल जाएगा भाई। अहूँ कह सकै छी यौ, लकड़ी जे बचल छै दऽ ने गोला। दऽ दै छियै, कहू ने हमरा। अहीं के कहै छी, अहाँ सुनबे नहि करै छी हमर बात तऽ। ककर सुनबै हम? पंडित जी का हम सुनने छियै, किछु काज नहि करा रहल। पंडित जी जो है नीचे आके चलाओ बेटा, आरती चलाओ। माचिस लगै छै, माचिस। माचिस दिया था ना, मैं नहीं आया उसको। कोनो कोनो मनीष नहि खर्च होइ छै, पंडित जी खर्च होइ लीलो जी के। इधर है। बेटा इस पे रख के नहीं जला, नीचे रखना है। गोदी में नहीं रखना। दूध में ना माचिस चाहिए। अरे है ये तो। अजी जला नहीं, कितना जला है? हाँ, चंद्रमा मनुष्य ए एक दिन क्या? चलो। चंद्रमा मनुष्याक्षो सूर्यो जायत सूत्राद्वा शुक्रान् जायत। जल उसने जो आरती की, एक निराजनम जल के नक, एक निराजनम एक दीप आरतिकम भगवते श्री सत्यनारायण। ऐसे जल के उसने जो ना जल के सुन, एक निराजनम एक दीप आरतिकम भगवते श्री सत्यनारायणाय नमः। कहाँ जा ऐसे आरती आरती ऐसे करके दो ना। सत्यनारायण कहाँ है? सामने में जो। चलो थाल बजाओ। ओम जय जगदीश हरे स्वामी जय जगदीश भक्त जनों के संकट दास जनों के संकट क्षण में दूर करे। ओम जय जगदीश हरे जो ध्यावे फल पावे दुख बिन से मन का स्वामी दुख बिन से मन का सुख संपत्ति घर आवे, सुख संपत्ति घर आवे, कष्ट मिटे तन का। ओम जय जगदीश हरे मात पिता तुम मेरे शरण रहूं मैं तुझकी स्वामी। जगदीश हरे तुम पालन करे स्वामी, तुम पालन करता मैं मूरख खलता, मैं मूरख खलतानी कृपा करो भगवता। ओम जय जगदीश हरे तुम हो एक अगोचर सबके प्राणपति स्वामी, सबके प्राणपति सभी मिलमुदयाम कि सविध मिलमुदयामय तुमको मैं सुमति। ओम जय जगदीश हरे दीन बंधु दुख हरता तुम मेरे स्वामी, तुम रक्षक मेरे अपने हाथ। उठाओ, अपनी शरण लगाओ, भार खरा तेरे। ओम जय जगदीश हरे। विषय विकार मिटाओ, पाप हरो देवा स्वामी, कष्ट हरो देवा, श्रद्धा भक्ति बढ़ाओ, श्रद्धा बढ़ाओ, संतन हरि सेवा। ओम जय जगदीश हरे। तन मन धन सब है तेरा स्वामी, सब कुछ है तेरा, तेरा तुझको अर्पण, तेरा तुझको समर्पण, क्या लागे मेरा। ओम जय जगदीश हरे। श्याम सुंदर जी की आरती जो कोई नर गाए, स्वामी प्रेम सहित गाए, कहत शिवानंद स्वामी, मन भजत हरि हर स्वामी, मन वांछित फल पावे। ओम जय जगदीश हरे, जय जगदीश हरे स्वामी, जय जगदीश हरे स्वामी, जय दीनानाथ हरे स्वामी, जय रघुनाथ हरे। भक्त जनों के संकट, दास जनों के संकट क्षण में दूर करे। ओम जय जगदीश हरे। कर्पूर गौरम करुणावतारम, संसार सारम भुजगेन्द्रहारम, सदा वसन्तं हृदयारविन्दे, भवं भवानी सहितं नमामि। त्वमेव माता च पिता त्वमेव, त्वमेव बन्धु च सखा त्वमेव, त्वमेव विद्या द्रविणं त्वमेव, त्वमेव सर्वं मम देव देव। जल लगाए एक राजन कर्पूर आरती भगवती श्री है ना। जल लगे बताए नीचे रखो, आरती ऐसे जल लेके ऐसे क्या शुरू में शुरू में क्या था? ऐसे थाली को नीचे रखिए, जल से भगवान को नीचे रखो थाली को, हाँ, जल से जल उसे लेके ऐसे एक राजन कर्पूर आरती भगवती श्री सत्यनारायणाय नमः। जल लेके ऐसे उसे के भगवान को जल। हाँ, सब भगवान के प्रसाद देता है। चलो हाँ, भगवान को नीचे बैठ। अहाँ दुनू आरती लगे, इम्हर आरती देखा दे सब। अहाँ अथी कऽ लिअ, प्रश्न कऽ लिअ, अहाँ कऽ लेब ना, अपने सब देखा देब। हाँ, अहाँ शंख में जल लऽ लिअ, शंख में जल लऽ लिअ, आरती लो पहले, शंख में जल लऽ लिअ। संग में जल लो। हाँ, थोड़ा जल ले लो शंख में, ऐना कर चेयर पे घूम जाओ। क्या करते हैं? चार तरह से करते हैं। आओ इधर से घूम के आओ, ऐसे आओ, यहाँ निकाह नीचे बोलो, दोनों आदमी, हाँ, थोड़ा जल ले लो शंख में। तुम भी ऐसे घूमो, ऐसे प्रणाम कर दो भगवान को। कुछ कुछ की भेल कुछ लऽ लिअ। कुछ हाथ में ले, ओ कुछ कुछ कुछ। हाँ, ऐना घूमो, यानि कानि च पापानि, यानि कानि च पापानि जन्म जन्मान्तरकृतानि च तानि तानि पश्यन्ति। मत कहियो ना, प्रतीक्षायाम पदे पदे एक दूसरे से दियो। यानि कानि च पापानि जन्म जन्मान्तरकृतानि च तानि तानि पश्यन्ति प्रतीक्षायाम। ओहिठाम ठाढ़ प्रणाम करू पहिले, तहन पूरा होइ छै। हाँ, प्रणाम करै छै फेर घूमै। यानि कानि च पापानि जन्म जन्मान्तरकृतानि च तानि तानि पश्यन्ति दक्षिणायाम पदे पदे। तीन बेर भऽ गेल, प्रणाम करू। अपना देखो ठाढ़ प्रणाम करू, फेर आओ चारिम बेर। अयो पापोहम पाप कर्माहम पापात्मा पाप संभव त्राहि माम पुंडरीकाक्ष सर्व पाप हरो हरि। जल खसा दियो भगवान ला। हाँ, खसाओ। अरे भगवान लग गया, ऐसा गलत बात है बिल्कुल। रिलैक्स ऑफ माइंड खोल नहीं देना बिल्कुल। जब समझ में ना आए ना तो सुना करो कान से, कान का इस्तेमाल करो। बैठो, जगह कैसे नहीं है? तुम हटाओ, आरती हटा दो, रखो बेटा, सबके आरती दिखा लग, आरती दिखा दे सब, बेसु आप बिछा बेसु आसन नहीं दो, संग रखूं मैं, तो तुम रखो संग के, ऐसा उसके नीचे चला गया, दक्षिणा माता के नीचे चला गया, उसके नीचे आसन नीचे चला गया, उसका आसन नीचे। तुम्हारा कहाँ गया? देखो इसका वो उसका है, दे इसको। बैसो नीचे, बैसो पहले। और बैठ लो डर। अरे बैसो जल्दी, अब भेज दिया बाहर, चलो ना। मिल गया, नीचे चला गया, बैठो आराम से। मिला दूसरा दो, मिल गया, चलो जल्दी आओ, पैर रखो नीचे। ये ले। हाँ बेटा, भऽ गेल आरती में दऽ देबै, ओ अगले दऽ दै छियै, मुँह ओकरा दियौ ना, छोड़ू। अरे जल्दी आ, ये गुरु जहाँ पूजा के लिए कहाँ डालने? यहाँ पूजा किया ना, भाई से वापस हाँ, जैसे कि भूवश्व आदि पंच देवता तुलसी क्षमस्व स्वस्थान, भूवश्व श्री विष्णु तुलसी प्रसीद क्षमस्व स्वस्थान, भूवश्व महालक्ष्मी पूजितास्त प्रसीद मयि रमस्व, भूवश्व महासरस्वती पूजितास्त प्रसीद मयि रमस्व, भूवश्व श्री श्री आदिपुरुष तुलसी प्रसीद क्षमस्व स्वस्थान, श्री अनादिपुरुष तुलसी प्रसीद क्षमस्व स्वस्थान, श्री इंद्रादिक दस दिक्पालाः तुलसी प्रसीद क्षमस्व स्वस्थान, गुरुवश्व श्री साधिदेवत गत्यधिदेवत विनायकादि पंचक सहित नवग्रहा तुलसी प्रसीद क्षमस्व स्वस्थानं गच्छत, गुरुवश्व श्री हनुमंत सहित सहस्रांशुणौ तुलसी प्रसीद क्षमस्व स्वस्थानं गच्छत। फिर गुरुवश्व श्री अहाँ कहबै खाली, बुझलियै? अखन महादेव के कहलियै। गुरुवश्व श्री साम्ब सदाशिव तुलसी प्रसीद क्षमध्वं स्वस्थानं गच्छ। हर हर महादेव का खसाओ, हम मुंह पर बजाओ, अबे ना ना बजाओ, महादेव के ना कथा का बाम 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 पहले गाल बजाओ, हाथ नीचे रखो, बजाना ना कर दो। हां बस बोल, हाथ धो लिया, हाथ धो लिया, हां खसाओ महादेव के, महादेव के खसा दियो, खसाओ मार चलती ना ले महादेव, महादेव ऐसे गिरा बेटा, सुनो ये खड़े हैं महादेव, इनको ऐसे गिरा देंगे, हां गिराओ नीचे, गिराओ प्यार से करके, अब ऐसे साथ समेट, दोनों महादेव ऐसे साथ समेट लो, फूल पत्ती समेटो, दोनों हाथ से महादेव को उठा के सर में लगाओ, फूल पत्ती सब समेट दो, महादेव दोनों सारा मिला दो, ऐसे ना सारा एक मिला दो, हां सर में लगाओ, दो आओ उठाओ, तुम उठाओ उठाओ ना, वही काम, हां ऐसे सर में लगाओ, तो काल हर, कष्ट हर, रोग हर, दुख हर, दोष हर, दायता हर, उमाकांत त्रिपुरारी, हे मृत्युंजय, हे गंगाधर, हे शिव शंभु आहिमाम, हे मृत्युंजय, हे गंगाधर, हे शिव शंभु आहिमाम, बम हर हर महादेव। हाथ धो लिया, अरे बेटा खड़ा नहीं करना, हाथ धो लिया, भगवान सत्यनारायण स्वस्थान नहीं होइ छै ना, खाली अथी नहि छै ने। अच्छा चलो अब अहाँ शिक्षा अहाँ कऽ देलियै, आब प्रसाद होइ छै ने कम से कम दोना छै 5 राउंड से 5 बजे तक। पहले तो हां दक्षिणा से कम कर लीजिए, दोना करो सो तीन लगे हाथ दक्षिणा से कम कर लीजिए, नहीं दोना कुर्सी में, हां कुर्सी लगे हाथ में दोना कर लीजिए, तीन लगे। पायलं पायसं तयो अस्यां रात्रौ स्वयं कृतैतत् मासानां मासोत्तमे मासे अगहन मासे शुभे शुक्ले पक्षे शुक्लस्यायां शुभतिथौ बुधवासर पितायां गोत्र नाम ललिय सर्वणः आगे मम जन्म दिवसे उपलक्षे यथा अव्यथा अंगदेवता पूजा पूर्वक सत्यनारायण पूजनम हवनम तत्कथा श्रवणम अहं कृत्वा तेन यद्दीयमानमूल्यं एतावत् द्रव्यमूल्यं गणमग्नि देवतं यथानां गोत्राय ब्राह्मणाय दक्षिणां सम्प्रददे। ल प्रसाद ल 5 ब्राह्मण छ न 5 थोड़ा थोड़ा प्रसाद चढ्नु त गई चम्मच ले चम्मच चम्मच ले 5वटा चनामै एउटा चनामै जाने प्रसाद यो सातवटा छ हो जानै प्रसाद नहीं हो चीज वो प्रसाद तो दूर हमरा छुट्टी दे मालिक अहाँ के ई भैया से बुझ लै छथिन है अहाँ 6 बजे तक बैसल छी 5:30 बजे से बुझलियै ने हम बैसल नहि छियै। देखै छियै हे पूछ एकटा विद्यार्थी भेलै एकटा लाल भेलै ने कानून किनका ओते घसले नहि पड़ल मतलब एक्स्ट्रा पड़ल छै देखियौ तो बात बनबे करी बेटा सुनू एक बेर चनामे लऽ लिअ प्रसाद लऽ जाउ एक बेर अहाँ चनामे दऽ दियौ एक बेर ओ चनामे दऽ दियौ एक बेर अहाँ प्रसाद एक बेर 5 मिनट दऽ दियौ पहिले आराम से एक पर नहीं खसा आलू बेकार नहीं करो एक ही काम करो वो दूसरा वाला स्नान करा दीजिए। प्रसाद लऽ जाऊ बेटा एउटा प्रसाद खाएर जाऊ यो एहिमे मिला दिउँ न एके भएछ दुनू दुनू एकमे मिला दिउँ यदि मलाई जाऊ दुनू एके भयो जाऊ एउटा प्रसाद एक मिनट दियो चम्मच पहले ये दे दो उस तरफ में जाइए और चंदा में बात करिए। 5 3 हो गए 5 को टारगेट दो कम 5 को बांटना 3 हो गए 2 5 के बदले 8 दो दियो 8 दो दियो खत्म करो। उठा के बाद दिलिए उठा नहीं दिलिए जय श्री राम। Bye. ई सैमसंग के फोन छै। भऽ गेलै पंडीजी पूजा? हमरा तऽ भऽ गेलै। अहाँके किछु कमी बुझाइ तऽ कहि दिअ। आब बुझि जहन अहाँ की अहाँ जहन पूरा कऽ देलियै तऽ हम की करियै? हम नहि लागल। अहाँके किछु इच्छा हुए कहू, सेहो करबै। अहाँ गुरु छी। ककर? अहाँ पंडित छी। हम सब अभी कहबै गुरु छी तऽ हम ककर गुरु छी? हम चेला सिद्ध करबै। ई सैमसंग के फोन। आप व्रत तोड़ि लेबै ने? 9 मतलब चंद्रा मिर्च ओम मा काल मृत्युहरणम अयो अकाल।